सर्वेभ्यः अद्यतन कार्यक्रमे स्वागतम्। अस्माकं वेद संस्कृत समिति पक्षतः सनातन धर्म एवं संस्कृत अनुसारकः जनानां प्रति अपि हार्दं स्वागतं धन्यवादान् अपि प्रेषयामि। भारत मातरं प्रति अत्र अस्माकं वेद संस्कृति समित्याः अनुसरणमस्ति, संस्कारमस्ति। भारत मातरं प्रति भक्ति प्रदर्शनम् आरम्भसमये अन्तिमसमये अपि करणीयम्। अतः प्रारम्भं वन्दे मातरं गीतं गीत्वा अस्माकं कार्यक्रमस्य आरम्भं करिष्यामः। अहं वन्दे मातरं गीतं गातुम् अस्माकं राळ्ळपल्ली हेमा महोदयम् आह्वयामि। महोदये आगच्छन्तु, कृपया वन्दे मातरं गीतं गायन्तु। धन्यवादः। वन्दे मातरं वन्दे मातरं सुजलां सुफलां मलयज शीतलां सस्यश्यामलां मातरं वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनी पुल्लकुसुमिता द्रुमदलशोभिनी सुहासिनीं सुमधुरभाषिणीं सुखदां वरदां मातरं वन्दे मातरम् वन्दे मातरम्। धन्यवादः। धन्यवादः महोदये। तदनन्तरं वयं देवतानां प्रति कार्यक्रमस्य सम्यक् रूपेण प्रचलनार्थं देवतानां प्रति अपि वयं प्रार्थनां कुर्मः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवत् व्याप्तदेहाय
दक्षिणामूर्तये नमः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ओम शांति शांति शांति। मातृदेवो भव पितृदेवो भव आचार्य देवो भव अतिथि देवो भव। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। अस्तु सर्वे धन्यवादः। अस्माकम् अद्यतन वक्ता प्रवेशं कृतवान् वा महोदय? बाबू महोदय दृष्टम्। अस्तु सर्वेभ्यो पुनः नमस्कारं व्यवहरामि। आह्वानम् अद्यतन अस्माकं वक्ता डॉक्टर PTGV रंगाचार्युलु महोदयं सहृदयं गौरवम् आह्वयामि महोदय। नमस्कारः। किंचित् समयं स्वीकृत्य यथा अहं जानामि तथैव किंचित् परिचयं महोदयस्य परिचयं कुर्वन् वयं प्रयत्नं कुर्मः चेत् बहु कालम् आवश्यकं। महोदयेन बहूनि ग्रन्थानि लिखितानि। प्रप्रथमं तु महोदयस्य पठनविषये स्वीकुर्मः चेत् महोदय सरस्वती जन्मस्थानम् इति वयं सर्वे चिन्तयामः विजयनगरं। विजयनगरे महोदयस्य विद्याभ्यासम् अभवत्। एवमेव महोदयस्य उद्योगमपि विजयनगरे अपि अभवत्। महोदय उन्नत विद्या MA तेलुगु संस्कृतं ज्योतिषं फिलासफी इति एवं BOL अपि कृतवान् महोदय। तदनन्तरम् आचार्य पदमपि प्राप्तवान् विशिष्टाद्वैत वेदांत पक्षे। तदनन्तरं साहित्यरत्न इति हिंदी माध्यमे। तदनन्तरं महोदय आचार्य वारधि इति आंग्लमाध्यमे वदामः PhD इति डॉक्टरेट अपि महोदय कृतवान्। बहूनि गौरवपदान्यपि महोदय प्राप्तवान्। प्रप्रथमं तु संस्कृत कला प्रपूर्ण इति अत्युन्नत। तदनन्तरं संस्कृत नव्य शतावधानी इति अपि महोदय भारत राष्ट्रपति पक्षतः अपि सम्मानितः। तदनन्तरं कवयित्री मोल्ल साहित्य पुरस्कार गृहीता, विद्वान्मणि भूषण, संस्कृत विज्ञान भारती, संस्कृतांध्र भाषा कंठीरव, कालिदास प्रतिस्पर्धी इत्यादिक पदानि बिरुदानि महोदय प्राप्तवान्। तदनन्तरं महोदयेन 30 पुस्तकानि लिखितानि। श्रीकृष्णानंद तीर्थ पूजा कल्पम, कूर्मनाथ सुप्रभातम, शिरडी साई सुप्रभातम। तेलुगु माध्यमे अपि मन महर्षुलु
आधुनिक विज्ञानमु इति विषये अपि महोदयेन लिखितम्। अष्टोत्तर शतधर्म सूक्ष्ममुलु इत्यपि महाकवि कालिदास काव्य शतावधान संस्पर्शिनी इति ग्रन्थमपि महोदयेन लिखितम्। संस्कृतांध्र पंचम महाकाव्यालु ఒక పరిశీలన इति तेलुगु माध्यमे लिखितवान् महोदयेन लिखितं महोदयेन। संस्कृत नव्य शतावधान संदर्शिनी इत्यपि एतानि उप 30 ग्रन्थान् महोदयेन लिखितम्। अस्तु महोदय, अस्माकं भाग्यमस्ति भवान् अत्र अस्माकं मध्ये उपस्थितः अस्ति। कृपया अहं प्रार्थनां कृत्वा चरणस्पर्शं कृत्वा प्रार्थयामि अस्माकं भवतः प्रार्थनाम् आरम्भं करोतु इति। धन्यवादः महोदय। ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। विशेषवित्पारिषदेषु नाथ विदग्धगोष्ठी समरङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः। नमो नमः। सर्वेभ्यो महाजनेभ्यो नमांसि भूयांसि। मम नाम डॉक्टर PTGV रंगाचार्युलु। अहं कृष्णामण्डलवासी। कृष्णा जिल्ला इति वदति किल। कृष्णा नद्याः तीरे कृष्णा जिल्ला तत्र श्रीरंगपुरम् इति मम स्वग्राममस्ति। श्रीकाकुल आन्ध्रमहाविष्णुदेवालयः तत्र। विद्याभ्यासः मछलीपत्तने भाग्यनगरे च वेदान्तवर्धिनी सीताराम्बा कलाशाला विद्यार्थी व्यवहारः। उद्योगस्तु श्रीकाकुलं विजयनगर जिल्ला विजयनगरं जिल्ला मध्ये श्रीकाकुलं जिल्ला मध्ये च उद्योगं कृतवान्। इदानीं अद्य पुराणेषु विज्ञानविषयाः वैज्ञानिकविषयाः वैज्ञानिकविशेषाः इति विषयमधिकृत्य यावत् शक्यं संस्कृतभाषायां वक्तुं प्रयत्नं करोमि। मम गुरूणां कृपया एतत् कार्यं सिद्ध्यति। अत्र दोषाः भवन्ति चेत् ते दोषाः ममैव भवन्ति, गुणाः मम गुरूणां भवन्ति। यद्वेद प्रभुसंहितादधिगतं शब्दप्रधानाच्चिरम् इत्यार्थश्रवणात् पुराणवचनात् इष्टं सुहृत्संहितात् कान्तासंहितया यया सरसतामापद्य काव्यश्रिया कर्तव्ये कुतुकी बुधो विरचितस्यै कुर्महे इति प्रतापरुद्रीय नाम अलङ्कारशास्त्रे विद्यानाथेन प्रतिपादितम्। वेदाः प्रभुसंहिताः। वेदः नाम ज्ञानविशेषः। वेदः नाम ज्ञानं। ज्ञानं वेदः एव। वेदः कस्मात् समुद्भूतः? यस्य निःश्वसितं वेदाः इति। परमात्मनः निःश्वासरूपाः वेदाः। वेदाः इति वदन्ति बहुवचनं।
कति वेदाः अनन्ता वै वेदाः ज्ञानं ज्ञानम् अनन्तं भवति ज्ञानं नाम मोक्षे धीर्ज्ञानमन्यत्र विज्ञानं शिल्पशास्त्रयोः इति अमरसिंहः वदति मोक्षविषयकज्ञानम् एव मोक्षविषयकबुद्धिरेव ज्ञानम् इति व्यवहारः वयं तु सामान्यरूपेण वदामः ज्ञानमिति सर्वेषु विषयेषु टेक्निकल विषयमपि ज्ञानमिति व्यवहरामः सर्वमपि ज्ञानं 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 किं ज्ञानं नास्ति वा इति वदामः परन्तु ज्ञानमित्यस्य अर्थः मोक्षविषयकधीः बुद्धिर्मनीषा धिषणा धीः प्रज्ञा सेमुषी मतिः अतः धीः नाम बुद्धिः तस्मिन् विषये परमात्मनः विषये अतः वेदः नाम ज्ञानस्वरूपः ते वेदाः भगवतः उच्छ्वास निश्वास रूपाः अतः प्रप्रथमतया प्रपंचे प्रप्रथम विषयः नाम विद्या वेद विद्या एव परमात्मनः मुखारविन्दात् विस्तृता सा विद्या मुनयः ऋषीश्वराः तां विद्यां श्रुतवन्तः अतः श्रुतिः इति तस्य व्यवहारः लेखनरूपः नास्ति केवलं वाग्रूपः अस्ति श्रुतिः इति श्रवणं कृतवन्तः अतः तदेव पुनः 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 उक्त्वा श्रुतयः केवलं पुस्तकं दृष्ट्वा नास्ति केवलं मुखतः आगताः शब्दाः एव तत्र सः वेदः कीदृशः इति चेत् वेदः प्रभुसंहितः इति विद्या अलङ्कारशास्त्रे प्रतापरुद्रीय नाम अलङ्कारशास्त्रे विद्यानाथः उक्तवान् यत् वेदात् प्रभुसंहितादधिगतं शब्दप्रधानास्तिरं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि इति वदति तत्र विधि निषेधात्मकं तत्र वेदे विद्यते वेदे किमस्ति अर्थात् मानवस्य जीवन विषये यत् आवश्यकं तत् सर्वं वेदे एव अस्ति अतः सः वेदः कति संख्याकाः कतिधा विभक्ताः चेत् वेदव्यासमहोदयेन नाम पराशरस्य पुत्रेण पाराशर्येण कृष्णद्वैपायनेन तत्र ऋग्वेद यजुर्वेद सामवेद अथर्वणवेद इति तत्र चतुष्टयं वेदचतुष्टयं सः प्रकल्पितवान् तत्र किमस्ति इत्येतत् तत्र अपि च कस्मिन् एकैकस्मिन् युगे एकैकस्य वेदस्य प्रामुख्यं विद्यते कृतयुगे ऋग्वेदस्य प्रामुख्यं तदनन्तरं त्रेतायुगे जनाः होमादिकं न सन्तुष्टाः अतः तत्र कृतयुगं त्रेतायुगे होमः प्रथमं कृतयुगे किमस्ति वेदानां मन्त्राणां प्रामुख्यं ऋग्वेदः मन्त्रमयस्वरूपः यजुर्वेदः यज्ञयागादिकर्म सामवेदः संगीतादिगानादिकर्म भगवतः स्तोत्रादिकम् अथर्वणवेदः मंत्र तंत्रादिकं तत्र वैद्य विद्या इत्यादिकं सर्वं तत्र विद्यते अतः तदनन्तरं यज्ञयागादिकं नाम यजुर्वेदः तदनन्तरं सामगानं स्तोत्रादिकं भगवतः स्तोत्राणि तदनन्तरम् अथर्वणवेदरूपेण तत्र यान्त्रिकस्वरूपं सर्वं तत्र निक्षिप्तमस्ति अतः अपि च अस्माभिः अवधेयः अस्मिन्नेव विषये वयं किञ्चित् ज्ञातुमिच्छामः तत्र कृतयुगे वयम् अस्माभिः उक्तं यत् वेदः प्रभुसंहितः इति प्रभुः नाम आदेशं ददाति यः आदेशं ददाति सः प्रभुः अर्थात् पूर्वकाले प्रारम्भकाले आज्ञां सर्वे एकैकस्य नाम प्रभोः आज्ञां नो चेत् अधिकारिणः आज्ञां
गृहे यः ज्येष्ठः भवति तस्य आज्ञां सर्वे अनुसरन्। इदानीं तदनन्तरकाले किं जातं? प्रश्नं किमर्थं करणीयं, किमर्थं करणीयं, मातृदेवो भव किमर्थम् इति प्रश्नः। तदर्थं किं जातं? तदनन्तरं किं जातं? मित्रस्वरूपं पुराणम् आगतम्। कथम् उक्तवान्? यद्वेदात् प्रभुसंहितादधिगतं शब्दप्रधानाच्चिरम् यच्चार्थश्रवणात् पुराणवचनात् इष्टं सुहृत्संहितात्। पुराणवचनात् सुहृत्संहितात् स्नेहितरूपेण वेदः प्रभुसंहितः, पुराणं मित्रसंहितं नाम स्नेहितः। स्नेहितः यथा वदति तथा अस्माभिः चिन्तनीयम् इति। तथा तत्र केवलं सुहृद्रूपेण भाषणं करोति। तदपि तदनन्तरकाले मानवाः न अङ्गीकृतवन्तः। यावत्पर्यन्तम् अस्माकम् उपयोगः अस्ति मित्रवाक्येन सुहृद्वाक्येन तावत्पर्यन्तम् अङ्गीकुर्मः। यत्र चलचित्रं गच्छामः, समीचीनं गच्छामः इति। क्रिकेट् खेलितुं गच्छामः, समीचीनं गच्छामः। पठितुं पाठशालां गच्छामः, नैव नैव। अरे भवान् न जानाति रे, भवान् न अस्मिन् विषये भवान् तूष्णीं तिष्ठ, अहमन्यत्र, भवान् तूष्णीं तिष्ठतु, अहमन्यत्र गच्छामि वदति। अतः यत्र अस्माकम् उपयोगः तत्र हे स्नेहितस्य वचनं वयं स्वीकुर्मः। तदा मित्रवचनं नाम पुराणवचनं। पुराणं नाम पुराणवं पुराणं, पुरा अपि नवं, पुरा अपि नवं पुराणम् इति व्यवहारः। पुराणानि वेदस्य वेदं तदनन्तरं स्मृतं। वेदः नाम श्रुतिः, श्रुतिः तदनन्तरं स्मृतिः अभवत्। तच्च संस्मृत्य संस्मृत्य स्मृतयः लिखितवन्तः। श्रुतिः नाम केवलं श्रवणात्मकमेव। स्मृतिः नाम लिखितस्य पठनं। महर्षयः बहवः महर्षयः स्मृतिं लिखितवन्तः। 18 स्मृतयः सन्ति इति वदन्ति। स्मृतिः लिखितवन्तः। तदनन्तरं पुराणानि, कति पुराणानि विद्यन्ते? पुराणं नाम किम् इति अस्माभिः चिन्तितम् इतः पूर्वं पुराणवं पुराणम् इति। पुराणं सर्वेषाम् उपयोगं यस्मात् पुरा ह्यनतीति पुराणं तेन तस्मृतं पुरा परम्परां ह्यनतीति परम्परा विगत विषयं सर्वं वदति इति पुरातनस्य कल्पः विदुः इति। तदा पुराणस्य व्यवहारः तत्र। पुराणानि कति संख्याकानि सन्ति इति चेत् पुराणानि बहूनि पुराणानि सन्ति। तत्रापि 18 महापुराणानि अस्माभिः स्वीकर्तुं शक्यन्ते। कानि तानि चेत् मद्वयं भद्वयं चैव भ्रत्रयं वचतुष्टयम् अनापलिङ्गकूस्तानि पुराणानि प्रचक्षते। मद्वयं भद्वयं मद्वयं मकारेण द्वयं मत्स्यपुराणं मार्कण्डेय पुराणं भद्वयम् अर्थात् भविष्यत् पुराणं भागवत पुराणं मद्वयं भद्वयं चैव भ्रत्रयं ब्रा इति ब्रह्म पुराणं ब्रह्मांड पुराणं तदनन्तरं ब्रह्म वैवर्त पुराणं वचतुष्टयं वराह पुराणं वामन पुराणं वायु पुराणं वामन पुराणं वचतुष्टयम् अनापलिंग कोष्ठानि अग्नि पुराणं ना नारद पुराणं अनाप पद्म पुराणं लिं लिंग पुराणं गा गरुड पुराणं लिंग कूर्म पुराणं स्कांद पुराणम् इति 18 महापुराणानि विद्यन्ते। पुराणे पुराणस्य लक्षणं चेत् तत्र सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चेति पुराणं पञ्चलक्षणम् इति वदन्ति। सर्गस्य सर्गः नाम सृष्टिविषयः तत्र विद्यते। सृष्टिस्थितिलयात्मकः ब्रह्माण्ड उत्पत्तिः। प्रतिसर्गः कल्पान्ते पुनः सृष्टिः। वंशः देवता ब्रह्मर्षीणां गोत्रक्रमः। मन्वन्तरं स्वायंभुवादि 14 मनुचरितं। वंशानुचरितं सूर्यचन्द्रवंशीयानां राज्ञां जननम् इत्यादि लक्षणानि तत्र विद्यन्ते पुराणेषु।
अतः 18 महापुराणानि विद्यन्ते। 18 महापुराणेषु किमस्ति यत् प्रथमं वयं पश्यामः, पुराणस्य प्रयोजनं किं चिन्तनीयं, पुराणस्य लेखनप्रयोजनं, पुराणस्य पाठप्रयोजनं किं, पुराणस्य श्रवणप्रयोजनं किम् इति चेत् समाजे नीतिबोधनं पुराणस्य प्रयोजनम्। साङ्घिक सामाजिक राजकीय विज्ञान बोधनम् अत्र दृश्यते। यस्य कस्यापि शास्त्रस्य विपुलीकरणं पुराण प्रयोजनं नास्ति। सर्वशास्त्राणां विपुलीकरणमेव तत्र लक्ष्यं। मानव आङ्घिक स्थितिम् अनुसृत्य गाथारूपेण तस्य आवश्यकं शास्त्रं पुराणं बोधयति। राज्ञः अस्त्रशस्त्रादि उपयोगज्ञानम् आवश्यकम्, अतः तेभ्यः तादृशं ज्ञानं बोधयति। भौगोलिकपरिस्थितिः ज्ञापयति। इहलोके सुखजीवनाय आवश्यकं वस्तुजातं विवृतं करोति। विज्ञान विस्तार एव पुराण प्रयोजनं। जातीय भावनां प्रचोदयति पुराणं। प्राचीन चरित्र निर्माणार्थम् उत्तम साधनानि पुराणानि एव इति। अतः पुराणस्य प्रयोजनं तदस्ति। इदानीं पुराणेषु वैज्ञानिकं विज्ञानं, पुराणे विज्ञानं किमस्ति, किमर्थं विज्ञानं, विज्ञानशास्त्र उपयोगः कः चेत् सर्वेषां मानवानां सुखजीवनाय विज्ञानस्य आवश्यकता वर्ति। विज्ञानस्य उपयोगः कः, किमर्थं विज्ञानम् अस्माभिः अध्येतव्यं चेत् सुखजीवनाय, मानवस्य सुखजीवनाय विज्ञानम् आवश्यकम्। इहलोके प्रकृत्याः शत्रुभ्यः व्याधिभ्यः मानवस्य हानिः उत्पद्यते। मानवस्य त्रिप्रकारेण हानिः अस्ति आगच्छति। प्रकृतिद्वारा हानिः भवति, शत्रुद्वारा हानिः भवति, शरीरे व्याधिद्वारा हानिः भवति। तादृश हानिनिवारणार्थं विज्ञानम् आवश्यकम्। तदनन्तरं प्रकृतिद्वारा नाम शीतवातादयः, चक्रवात जञ्झावातादयः, भूकम्पादयः प्राकृतिकः हानिरूपेण व्यपदिश्यन्ते। सूर्यशक्त्या वातावरण परिवर्तनेन खाद्यपदार्थैः प्राकृतिक हानिः संभवति। तेभ्यः रक्षणाय विज्ञानस्य आवश्यकता अस्ति। तदनन्तरं शत्रुभ्यः, जन्तुभ्यः, पशुपक्षादिभ्यः, शत्रुभ्यः मानवेभ्यः अपि मानवस्य हानिः दृश्यते। जन्तूनां पशुपक्षादीनां स्वायत्तीकरणाय, शत्रुनाशनाय विज्ञानशास्त्रस्य आवश्यकता अस्त्येव। ग्रहान्तरवासिभ्यः, क्षिपणी इत्यादि अन्वायुधेभ्यः, विदेशेभ्यः अपि मानवस्य हानिः भवति। तद्रक्षणाय विज्ञानशास्त्रस्य आवश्यकता। परिशोधनानि कृत्वा नूतन आयुधानां निर्माणं करणीयं। शत्रूणाम् उपरि आत्मरक्षणाय तेषां प्रयोगः करणीयः, न तु युद्धरूपेण। तत्र आत्मरक्षणमेव अस्माकं कार्यं। आत्मरक्षणार्थं वयं अहं शक्तिमान् भवेत्, वयं शक्तिमन्तः इति। तदर्थं विज्ञानस्य आवश्यकता। तदनन्तरं व्याधिभ्यः, तृतीय शारीरिकमानसिकव्याधिभ्यः अपि रक्षणम् आवश्यकं। शरीरमाद्यं खलु धर्मसाधनम् इति महाकविः कालिदासः उक्तवान् किल कुमारसम्भवे। अपि क्रियार्थं सुलभं समित्कुशं जलान्यपि स्नानविधिक्षमानिते। अपि स्वशक्त्यात् तपः प्रवर्तते पुराण शरीरमाद्यं खलु धर्मसाधनम् इति उक्तवान् किल। तत्र पार्वतीमुद्दिश्य कालिदासः नाम वटुः आगत्य तथैव मानसिकरक्षणम् आवश्यकं। तत्र विषवायुप्रयोगात् विषज्वरादयः आपतन्ति, तेषां दूरीकरणाय अपि विज्ञानम् आवश्यकम्। अर्थात् मानवस्य सुखमयजीवनाय विज्ञानशास्त्रस्य आवश्यकता विद्यते एव। अतः अस्माकं पुराणेषु अपि विज्ञानविशेषाः तत्र तत्र प्रदर्शिताः। 18 पुराणेषु वयं किञ्चित् तत्र स्थालीपुलाकन्यायेन एकैकं दृष्ट्वा उपरि अग्रे गच्छामः। तत्र विज्ञानं नाम उक्तमस्माभिः इतः पूर्वमेव। विज्ञानं शिल्पशास्त्रयोः इति। शास्त्रमो शिल्पमो कला इत्यादि सर्वं विज्ञानं भवति। खगोलविज्ञानं प्रथमम् अस्माकं खगोलविज्ञानम् आवश्यकं। खगोलविज्ञानं पुराणेषु विद्यते वा इति। पौराणिकं खगोलविज्ञानं कीदृशः अस्ति,
भूमेर्योजनलक्षं तु सौरं मैत्रेयमण्डलं लक्षाद्विपा लक्षाद्विप दिवाकरस्यापि मण्डलं शशनस्थितं पूर्णे शतसहस्रेषु योजनानां निशाकरात् नक्षत्रमण्डलं कृत्स्नम् उपरिष्टात् प्रकाशते। ఇది తత్ర భూమేః లక్షయోజనదూరే సూర్యమండలం జాగర్తి ఇతి తదుపరి లక్షయోజనదూరే చంద్రమండలం ఆవతిష్ఠతి తతోపి ఉపరి లక్షయోజనదూరే నక్షత్రమండలం ఇది తత్ర అత్ర ते अस्माकं ऋषयः पुराणेषु लिखितवन्तः। अतः तत् सर्वं पुराणं खगोलविज्ञानं भवति। अपि च तत्र सूर्यमण्डलवर्णनमपि तत्र विद्यते। सूर्यमण्डलं नाम विष्णुपुराणस्य द्वितीयांशस्य अष्टमनवमाध्यायोः सूर्यमण्डलस्वरूपस्वभावादिकं ज्योतिषशास्त्रानुसारेण सुष्ठु उपवर्णितम्। अत्र अहोरात्रादि सर्वविधिकालव्यवस्थायाः सूर्यः एव कारणभूतः। वस्तुगत्या सूर्यस्य उदय अस्तमने एव नैव वयं वदामः सूर्यः अस्तङ्गतः सूर्यः उदेति इति। तत्र नास्ति। वस्तुरूपं वयं पश्यामः अस्तमयं नास्ति। अनन्तरं उदयः सूर्योदयः अपि नास्ति। तत्रैव सूचितमस्ति विष्णुपुराणेऽपि उदयास्तमये चैव सर्वकालं तु सम्मुखे विदिशासुत्वशेषासु तथा ब्रह्मन् दिशासु च नैव अस्तमनमर्कस्य न उदयः सर्वदा श्लोकः इति। उदयास्तमवाक्यं हि दर्शन अदर्शनं रवेः। दर्शनं नाम सूर्यदर्शनम् अस्माकं उदयं भवति, अदर्शनम् अस्तमयं भवति। केवलं तावदेव इति विज्ञानविशेषः एषः इति वदति। तदेव न सूर्यः सर्वजगदाधारकः इति तत्र वदति। सूर्यः सर्वजगदाधारकः इति पुराणे विद्यते एव। भगवान् सूर्यः अष्टभिः मासैः रसात्मकानि जलानि आदाय मेघद्वारा वर्षति। ततश्च अन्नं सम्पद्यते अन्नेन जगत्प्रणिति। भगवद्गीतायामपि अन्नेन अस्ति किल तत् अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः इति वदति तदेव। अतः अत्रापि यज्ञात् भवति पर्जन्यः, यज्ञः कर्मसमुद्भवः तदैव। ततः विवस्वानष्टभिर्मासैः आदाय आपः रसात्मिकाः वर्षति अम्बुततश्चान्नम् अन्नात् अत्यखिलं जगत् इति तत्र विष्णुपुराणे स्पष्टरूपेण दर्शितमस्ति। अतः सूर्यः जगदाधारकः। तदेव न मेघोत्पादकः सूर्यः अस्ति। मेघः नाम कः इति चेत् अस्माकं महाकवि कालिदासः उक्तवान्। कुत्र मेघसन्देशे धूमज्योतिस्सलिलमरुतां सन्निपातत्वमेघः सन्देशार्था इति श्लोकः। धूम ज्योति सलिल मरुत्। धूमः ज्योतिः अग्नि, सलिलं जलं, मरुत् वायुः। एतेषां सम्पर्कमेव संघटनमेव मेघः इति वदति। अत्र वदति मेघैः संश्लिष्टं जलम् औषधीपोषणद्वारा लोकानां जीवनाय सम्पद्यते इति तत्त्वमुद्घोषयन्ति पुराणानि। तदेव सूर्यग्रहस्य अवस्थानम् उपवर्ण्य तदा कारकं तत् सञ्चारप्रकारं कालप्रचोदकत्वेन ज्योतिर्मण्डले तस्य स्थानं विष्णुपुराणं दर्शयति। अतः सूर्यः स्वीयैः तीक्ष्णकिरणैः सर्वजगतः जलमादाय स्वीयवायुनाडीमयैः किरणैः सोमं पुष्यति। नालैः भूम अग्निवायुरूपेण अभ्रेषु तानि जलानि नालोक्षिप्तानि विक्षिपति। यतः किल सूर्यकिरणानि निक्षिप्तानि न भ्रस्यन्ति तत एव अभ्राणि, अभ्रम नाम न भ्रस्यन्ति इति मेघानां व्यवहारः। अभ्रस्थिताः आपः वायुप्रेरितः सन्तः अधो निपतन्नस्ति। अपि च एकः विषयः अस्ति। सहस्रगुणमुत्स्रष्टुम् आदत्ते हि रसं रविः इति प्रजानां वदति सः कुमारसम्भवः रघुवंशे वदति प्रजानामेव भूत्यर्थं शताभ्यो बलिमग्रहीत् सहस्रगुणमुत्स्रष्टुम् आदत्ते हि रसं रविः। प्रजानाम् उपयोगाय एव महाराजः तेभ्यः करं स्वीकरोति। सूर्यः अपि पुनः सहस्रगुणं दातुं भूमितः जलं स्वीकरोति।
वर्षं ददाति इति तत्र तत् सूर्यस्य विषयं वदति। तदनन्तरं अपि च अस्माकं विषयः अपि चन्द्रः लोकोपकारकः तदपि अस्ति। चन्द्रः देवान् शिते पक्षे कृष्णपक्षे तथा पितॄन् वीरुधा च अमृतमयैः शीतैः अप् परमाणुभिः अप् नाम जलम् इति तत्र वीरुधा नाम वृक्षाः एतान् औषधिवृक्षान् चन्द्रः पोषयति इति लता इति तत्र विद्यते तत्र लिखितमस्ति। अपि च यदा आदित्यगतं तेजः जगद्भासयते किलं तच्चन्द्रमसि यच्चाग्नौ तत्रेण विद्युं तत्र एतत् विद्धि माम तत्रेदं तत्रेदं विद्धि मामकम् इति भगवद्गीतायां स्पष्टम् उक्तमस्ति। अतः चन्द्रः अस्माकम् उपकारकः इति तस्य विज्ञानविषयं वदन्ति। अपि च चन्द्रमण्डलस्य उपरि जलं विद्यते इति तत् विज्ञानविषयः। सः विषयः चन्द्रमण्डलस्य उपरि जलं विद्यते इति वार्तापत्रिकायां 2000तमे वर्षे मार्च मासे 7 दिनाङ्के चन्द्रुडिपै नीरु परिशोधनक उत्प्रेरकरम् इति तत्र चन्द्रुडिपै समृद्धिगा नीरु तत्र जनाः उक्तवन्तः। एतत् अस्माकम् उपयोगः। वेदेषु किमस्ति आपो सलिलमये अपि शशिनि सलिलमये शशिः नाम चन्द्रः चन्द्रः सलिलमयः जलेन निक्षिप्तः। एतत् सर्वं विज्ञानविषये किल भोः। अपि च एतत् तदनन्तरं भूगोळविज्ञानं वयं किञ्चित् पश्यामः। भूगोळः अस्ति किल वयम् इदानीं सनातनं व्यवहारं वदामः। भारतः इति नाम श्रवणादेव भारतदेशस्य भारतः इण्डिया इत्यस्य अपेक्षया भारतः इति स्थापितवन्तः प्रमुखाः ज्येष्ठाः। तेषां नामश्रवणादेव केषाञ्चन जनानां मनस्सु भीतिः उत्पादिता। तत् वयम् एकवारं पश्यामः। सप्तद्वीपा वसुन्धरा भूमण्डलं सर्वं सप्तद्वीपावृतम्। तथा प्रियव्रतो ददौ तेषां पुत्राणां मुनिसत्तमा सप्तद्वीपानि मैत्रेय विभज्य समहात्मनाम् इति तत्र विष्णुपुराणे उल्लिखितमस्ति। प्रियव्रतः नाम राजा निजपुत्रेभ्यः इमां सर्वां भूमिमपि सप्तद्वीपैः विभाजनं कृतवान्। तत्र जम्बूद्वीपः, लक्षद्वीपः, शाल्मलद्वीपः, कुशद्वीपः, क्रौञ्चद्वीपः, शाकद्वीपः, पुष्करद्वीपः इति तत्र जम्बूद्वीपे वयं सर्वे प्रतिदिनं वयं सङ्कल्पं वदामः। जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे इति वदामः। तथा भरतवर्षे अस्ति एव भरतखण्डः इत्यपि अस्ति एव। भरतनाम अस्माकं भारतनाम भारतदेशः इति नाम इदानीन्तन नास्ति, पुरातननाम। अतः जम्बू रक्षाद्वयौ द्वीपौ शाल्मली च अपरो द्विजा कुशः क्रौञ्चः तथा शाकः पुष्करश्चैव सप्तकः। प्रथमं प्रथमं वर्षं ततः किं पुरुषं स्मृतम् तत्र भारतवर्षः इति वक्तुं शक्यते अस्माभिः। जम्बूद्वीपः इति तत्र चित्रमपि अस्माकं पूर्वजे दर्शितवन्तः। केवलं तत् तदनन्तरं किं जातं तत्र पाश्चात्याः अपि तेषाम् अङ्गीकृतवन्तः। कथं कैप्टन स्पीक नाम भूगोल स्वभाव अभिज्ञेन मिश्रदेशे प्रवहन्त्या नीलनद्याः समुद्गमः पौराणिकवृत्तादेव स्वीकृतः। पुराणेषु आफ्रिकादेश सम्बन्धिन्याः अस्याः नीलनद्याः समुद्गमस्थानं कुशद्वीप इति निश्चितम्। अतः तेऽपि अङ्गीकुर्वन्ति। तदनन्तरं चतुर्द्वीपत्ववर्णनं कुत्रचित् पुराणेषु चतुर्द्वीप तत्र विद्यन्ते। किमिति भद्रास्व भद्रास्व भारत केतुमाला उत्तरपूर्वक नाम चतुर्द्वीपत्वेन महाद्वीपस्तु विख्याताः चत्वारः पत्रसमुचिताः भद्रास्वं भारतं चैव केतुमालं च पश्चिमतमे इति तथा ज्ञातं। तत्र भारतनाम पुरातनतः अस्ति, इदानीं नास्ति। किमुद्वर्षत्वेन यद् उपवर्णितं तदेव भारतम्। इदानीं वयं वदामः चीना इति वदामः किल, तद् भद्रास्त्रवर्षम् इति। तथा तत्र विशेषाः बहवः सन्ति। तत्र विद्यमानाः विशेषाः अस्माभिः वक्तुं न शक्यते। अपि च भारतं नाम उत्तरं यत् समुद्रस्य
भारतस्यैव दक्षिणं वर्षं तत् भारतं नाम भारती यत्र सन्ततिः इति विष्णुपुराणे स्पष्टतया उक्तमस्ति। अत्रैव तादृशवर्णनं तदनन्तरं सप्तद्वीपानां वर्णनं हिमवान् हेमकूटस्य निषदस्यास्य दक्षिणे नीलश्वेतस्य शृङ्गी च उत्तरे वर्षवती च तथा जम्बूद्वीपे एते सर्वे उक्तवन्तः। एतत् सर्वम् अस्माकं पौराणिकविज्ञानं नाम भौगोलिकं नास्ति, तत्र अस्माकं भूगोलसम्बन्धितं विज्ञानं सर्वं तत्र लिखितमस्ति। न केवलं तत् भारतदेशस्य विषयाः अपि तत्र प्रस्तुतः। गायन्ति देवाः किल गीतकानि धन्यास्तु ते भारतभूमिभागे स्वर्गापवर्गास्पदमार्गभूते भवन्ति भूयः पुरुषः इति तत्र तस्मिन् विषये चिन्तितमस्ति। अपि च पातालविषयमपि विष्णुपुराणं किल द्वितीयांशगतं पञ्चमाध्याये पातालानाम् उपवर्णनं 27-संख्याकश्लोकैः। यद्यपि क्वचित् क्वचित् पुराणेषु विरोधो यदि कल्पभेदादिभिः तत्र व्यवस्था सन्ति। अतल वितल नितल व्यवस्थिमान् इति तत्र व्यवहारः अस्ति। अपि च तत्रैव तस्माभिः किमुक्तं समाराध्य पुराणर्षिः गर्गः ज्योतिर्मृतत्वतः ज्ञानवान् ज्ञानवान् अकलं चैव निमित्तपठितं फलम् इति तत्र तस्मिन् विषये श्लोकानां विषये तत्र स्पष्टतया दत्तं। न केवलं तत् तदनन्तरम् अस्माभिः किञ्चित् अग्रे गच्छामश्चेत् वास्तुविषयः वास्तुविज्ञानमपि विज्ञानमेव। अस्माकं पौराणिकं विज्ञानं वास्तुविज्ञानमस्ति। तदाधारीकृत्य भागवते यदि चित्रमस्ति तत् एकं श्लोकं वदामः, नाम जले च स्थलवद्भ्रान्त्या मयमाया विमोहिताः। तत्र मयसभा अस्ति किल महाभारते, मयसभा सन्दर्भे तत्र जलं दृष्ट्वा जले च स्थलवद्भ्रान्त्या जलं दृष्ट्वा स्थलं चिन्तितवन्तः, स्थलं दृष्ट्वा जलमिति चिन्तितवन्तः। तत्सर्वं केवलं वास्तुनिर्माणद्वारा तत्र चिन्तितं तद्वास्तुविज्ञानमस्ति। केवलं तत् गृहनिर्माणादिविषयः अपि तत्र विज्ञानमस्ति तत्र दर्शितवन्तः। गृहनिर्माणादिविषये कस्मिन् काले निर्माणं करणीयमिति, गृहनिर्माणार्थं कीदृशः कालः इति चैत्रादि 12 मासेषु यदि चैत्रमासे वयं गृहनिर्माणं कुर्मः तदा व्याधिप्रदः भवति। वैशाखमासः धनरत्नप्रदः, ज्येष्ठमासः मूर्च्छुकरः, आषाढः भूर्च्यरत्नपशुवृत्तिकरः, श्रावणं भूर्च्यलाभः, भाद्रपदः हानिकरः, आश्वयुजः पत्नीनाशकरः, कार्तिकः धनधान्यवृद्धिः, मार्गशीर्षः अन्नवृद्धिकरः, पुष्यमासः सौरभयप्रदः, माघः बहुलाभदायकः, फाल्गुणमासः काश्चन बहुपुत्रलाभः इति तत्र अस्माभिः अस्माकं ज्ञानविज्ञानं दर्शितं। न केवलं तत् नक्षत्राणि अपि रोहिणी अश्विनी रोहिणी मूला उत्तरात्रयमैन्दवं स्वाति हस्तानुराधाश्च गृहारम्भे प्रशास्यते इति तत्र कस्मिन् काले किं करणीयमिति विज्ञानशास्त्रविषयाः अपि मत्स्यपुराणे अपि अस्माभिः दर्शितुं शक्यते। चैत्रे सर्वं मुख्यमस्ति। अपि च तत्र तेषां भूमीनां विषये तत्र भूमि कीदृशी भूमिः अपि आवश्यका इत्यपि अस्माकं द्रष्टुं शक्यते। न केवलं तत् इदानीं वयं वदामः बहुभूमिका अट्टकं नाम 5 स्टोरेड् 10 स्टोरेड् इति अस्ति किल, तत् 1 2 3 भूमिकायुक्तगृहाणि तस्मिन् काले प्रासादानि तस्मिन् काले आसन्। तत्र प्रथमो भूमिकक्षाया उपरिष्टात् प्रहीयते 12 सर्वान् भूमिकासु तत्र एकस्य भूमिकस्य नाम अस्ति उपरि स्थापितं। तत्र मध्ये कियत् आयामः भवति 12 अङ्गुलं 12 पादपरिमितं खलु फीट् भवेत् तत्र इति तत्र तत्सर्वं पुराणेषु तासां भूमिकानाम् औन्नत्यविषयेपि पुराणे स्पष्टता अस्ति। तत्र प्रथमभूमिका द्वितीयभूमिका तृतीयभूमिका तत्र अस्ति। न केवलं तत् गृहस्य परितः के वृक्षाः रोपणीयाः इति विज्ञानविषयकमस्ति। वृक्षाणां रोपणं वृक्षाणां स्थापनम् इत्यादिकमपि गृहस्य उत्तरेण सुखः प्लक्षः वटः प्राक्स्यात् गृहादितः उडुम्बरस्य याम्येन पश्चिमो अश्वत्थ उत्तमः वामभागे तथोद्यानं कुर्यात् वा
संशुभे गृहम् इति तत्र स्पष्टतया उक्तं। तत्र नाम वटवृक्षः कुत्र स्थापनीयः इति तत्र अश्वत्थवृक्षः कुत्र स्थापनीयः इति तत्र पुराणे विद्यते। तत्सर्वं वैज्ञानिकविषयमेव। तदेव न वेदादोषाः, गृहस्य वेदादोषाः भवन्ति किल, गृहदोषः वृक्षभेदः भवति चेत् ऐश्वर्यनाशः, कूपभेदः भवति चेत् भयभ्रान्तिः, क्षेत्रभेदः भवति चेत् धनहानिः, मार्गभेदः भवति चेत् बन्धनं, सभाभेदः भवति चेत् दारिद्र्यम्, उलूखलभेदः भवति चेत् दारिद्र्यं, तदा शिलाभेदः भवति चेत् शत्रुत्वं, छायाभेदः भवति चेत् निर्धनता प्राप्यते इति तत्र अस्माकं कृते तत्र अग्निपुराणे स्पष्टतया विज्ञानविषयकाः तत्र पाठिताः। न केवलं तत् गृहाणां निर्माणादिकमपि तत्र विभूतं सर्वतो भद्रं सन्ध्यावर्तं स्वस्तिकं रुचकं वर्धमानम् इति तत्र पञ्चभेदाः सन्ति। सर्वतो भद्रं नाम चतुर्षु भागेषु द्वाराणि भवन्ति गृहस्य, देवतानां राज्ञां शुभकरं भवति। सन्ध्यावर्तनं नाम पश्चिमभागे एव द्वारं न भवति, द्वारः अन्यत्र त्रिषु भागेषु द्वाराः विद्यन्ते। स्वस्तिकं नाम पूर्वभागे प्राग्भागे द्वारकं न भवति, रुचकं नाम उत्तरभागे द्वारकं नास्ति, वर्धमानं नाम दक्षिणभागे द्वारकं न भवति। लङ्कायां सर्वे तत्र सर्वाणि गृहाणि वर्धमानान्येव, वर्धमानगृहैश्चापि सर्वत्र सुशूषितामिति लङ्कानगरे तत्र श्रीमद्रामायणे अस्माभिः निर्मितम्। एतत् सर्वमपि एतत् लङ्कानगरम् एतत् विज्ञानविशेषमेव। तदेव त्रिशालागृहाणि, क्षेत्रं विशाला इत्यादिकं सर्वं तत्र गृहनिर्माणार्थं दारु वृक्षादीनां दारुनिर्माणम् आवश्यकं। कवाटस्य किम् आवश्यकं, दारुणा निर्माणं भवति। तत्र किमर्थं किमस्ति, तत्र पनस अशोक मधुक मधुक अर्पशाला सुभावः चन्दनं वसनं धन्यं सुरदारु हरिद्रमाः द्रव्याभ्यामेव इति तत्र वृक्षाणां नामानि तत्र लिखितानि। तत्र ये वृक्षाः न अनुपयुक्ताः भवन्ति तत्र क्षीरोद्भववृक्षाः न उपयोक्तव्याः, क्षीरयुक्ताः यत्र वयं वृक्षस्य किञ्चित् पर्णं वा ततः क्षीरम् आगच्छति, तादृशवृक्षाणि गृहनिर्माणार्थं न उपयोक्तव्यानि इत्यत्र। वटवृक्षादिकवतादयः पक्षीणां निवासादयः, विद्युद्घातपीडिताः वृक्षाः, अग्निवायुपीडिताः वृक्षाः, गजेन भग्नाः, देवालय नदी संगम कूपतटाका इत्यादि प्रदेशेषु विद्यमानाः क्षीरवृक्षोद्गतं दारु न गृहेण विनिवेशयेत् कृताधितासं ह्यगैः अनिल अनलपीडिताम् इति तत्र मत्स्यपुराणे उक्तमस्ति। अतः अपि च वृक्षाणां छेदनसमये, वृक्षाणां दारु आनयनसमयेपि हरिद्रावर्णनं विद्यते चेत्, यदि वयं वृक्षच्छेदनं कुर्मः तत्र हरिद्रावर्णनं भवति। हरिद्रा नाम आन्ध्रभाषायां पशुः, हरिद्रावर्णनं भवति चेत् वर्णं भवति चेत् तत्र वृक्षगर्भे गोधा निवासति इति, गोधः निवासं करोति, जन्तुः निवासं करोति तत्र वृक्षस्य मध्ये इति। वयं चलनचित्रं दृष्टवन्तः, अमरशिल्पी जक्कन्न इति, तत्र शिल्पं दृष्ट्वा तत्र तस्य पुत्रः जक्कन्नस्य पुत्रः तत्र सः आगत्य तत्र किं दृष्टवान्, ततः गर्भतः नाम शिलाया देवताविग्रहस्य गर्भतः मण्डूकः बहिरागतः। तथा वदति, मञ्जिष्ठा वर्णयुतं तरुच्छेदे तथा पीते गोधां विद्यात् चक्षणः, माञ्जिष्ठवर्णने वेगः स्यात् नीले सर्पानिवासनम्। यदि वृक्षः छेदनं कुर्मः तत्र नीलवर्णं भवति, तत्र सर्पः निवसति, तस्माभिः ज्ञातुं शक्यते। एतद् विज्ञानविशेषम्। अतः दारु आनयनार्थमपि किं कथम् इति, नक्षत्रेषु धनिष्ठा पञ्चकं त्यक्त्वा विष्ट्यादिकम् अतः परं प्रथमं बलिपूजां तु कुर्यात् वृक्षाय सर्वदा। तत्र पूजां कृत्वा तद्वृक्षस्य आनयनं करणीयं, गृहं प्रति आनयनं करणीयं। पूर्वच्छिन्नं तु गृह्णीयात् निमित्तशुकुनैः शुभैः इति एतत् सर्वं तत्र निर्मितम्। इतः पूर्वम् उक्तवान् मया मयसभाजनिर्माणं तत्र श्लोकः, स्थले गृह्णात् वस्त्रन्तं जलं मत्वा स्थले अपतत्, जले च स्थलवद्भ्रान्त्या मयमाया विमोहिताः।
तत्र जलं स्थलं दृष्ट्वा तत्र जलमस्ति दृष्ट्वा वस्त्रम् उपरि स्वीकृत्य गतवान् तत्र जलं नासीत् तत्र जलं नास्ति तत्र सामान्यरूपं दृष्ट्वा अत्र जलं नासीत् गच्छति जले अपतति इति तत्र मयस्य चित्रनिर्माण नाम गृहनिर्माण वैचित्र्यः एतदपि विज्ञानविषये एव अस्माभिः वक्तुं शक्यते तदनन्तरं शांति प्रक्रिया इत्यादयः सर्वान् वर्तते वास्तुरूपेण रथ्या निर्माणं रोड इत्यादिकं सर्वे रोड सर्वे इत्यादिकमपि पूर्वकाले तत्र उक्तवन्तः इति तत्र मत्स्यपुराणे लिखितमस्ति मत्स्यपुराणे एतत् सर्वं नगरात् योजनं केटात् ग्रामोऽर्थयोजनं दिक्रोशं परमासीमा सीमा चतुर्धनुः पुराणे तत्र लिखितमस्ति सर्वे अपि मेजर्मेण्ट्स् अनन्तरं सर्वे प्लान्स् इत्यादिकं सर्वे तत्र पूर्वकाले तत् विज्ञानं सर्वमपि अस्माकं पुराणेषु विद्यते एव न केवलं तत् देवालयादीनां विशेषाः तत्र विद्यन्ते वास्तुदोषनिवारणार्थं मत्स्ययन्त्रादिस्थापनं तदपि विज्ञानविषयमेव तदनन्तरं वृक्षविज्ञानं भवति वृक्षस्य वृक्षाः कीदृशाः इति दशकूपसमावापि दशवापि समूहृदः दशहृदसमूहपुत्रः दशपुत्रसमो द्रुमः इति तत्र वृक्षो रक्षति रक्षितः इति तत्र उच्यते तदेव किं करणीयं वृक्षस्य उपरि वृक्षारोपणविधिः कथं करणीयम् इत्यपि तत्र वृक्षारोपणं केवलम् अस्माभिः वृक्षस्थापनम् आनीय ततः नर्सरीं गत्वा एकं वृक्षमानीय तत्र स्थापयामः इति न करणीयं तदेव तस्य विषयः दर्शिताः न केवलं तत् तस्य जलसेचनमपि कस्मिन् समये तत् जलेन पूरणं करणीयं जलेन आर्द्रीकरणं करणीयम् इति तत्र स्पष्टतया दृश्यते तत्र इति तत्र स्पष्टतया तत्र वृक्षादोहदपक्षति इति तत्र विडङ्गघृत इत्यादिकं तत्त्वम् आयुर्वेदविषयं तत्र प्रस्तावितं गृहपरितः के के वृक्षाः इति पूर्वमेव अस्माभिः उक्तम् एकवारम् अनन्तरं विशिष्टवृक्षाः अपि कुत्र सन्ति इति विज्ञानद्वारा ते उक्तवन्तः केतुमालनामकवृक्षे दिव्यैः पत्रैः विभासुरः तत्र दिव्यो महावृक्षः पनसः पत्रभासुरः तस्य जत्वा फलरसं जीवन्ति समायुतं तत्र फलरसं पनसफलं भक्षणं कृत्वा तत्र दशसहस्रवर्षाणि जीवनं कृतवन्तः जनाः तत्र काल आम्ररसपानात् तु सर्वे च स्थिरजीवनाः चैनादेशे तत्र एकः वृक्षः अस्ति काल आम्रं नाम मामिडिका आन्ध्रभाषायां पीतफलं च्यूतफलम् इति तत् कालरूपं भवति कृष्णवर्णं भवति तत् पिबामः तस्य रसं पिबामः चेत् बहूनि वर्षाणि जीवति लिखितमस्ति एतत् सर्वं विज्ञानविषये एव रम्यकवर्षे महान्यग्रोधवृक्षः 11,000 दानि तागिते 11,000 जीवनं करोति इति तत्र वृक्षाणां विषये लिखितमस्ति एतत् सर्वं कीटाः अपि च कीटाहारवृक्षाः इदानीं वयं व्यवहारं बाटनी मध्ये ड्रोसिरा डिफ्यूजन् इत्यादिकमस्ति तदा डैनोसिना इत्यादिकं विशेषाः सन्ति अस्माकं बाटनी मध्ये तत्सर्वं तत् कीटाहारवृक्षाः इति तत्सर्वं पूर्वमेव निश्चितमस्ति विवृद्धाम शिरोग्रीवं कबन्धः कीटाहारवृक्षः तस्य शिरः नास्ति तत्र एतदपि तादृशमस्ति वामनवृक्षः चतुरस्री ड्रोसिरा निषञ्चित् युद्विक्योरिया उयोलिया इति चतस्रः वृक्षाः कीटाहारवृक्षाः इति सर्वम् अस्माकं पुराणेपि तत्सर्वं लिखितमस्ति तत्र मत्स्यपुराणे लिखितमस्ति न केवलं तत् रामायणे अपि रामायणं पुराणं नास्ति रामायणमहाकाव्यं तथापि पुराणरूपेण वयं वक्तुं शक्नुमः तत्रापि विद्यते न केवलं तत् वामनवृक्षाः इदानीं वयं वदामः किमिति बोनसाय वृक्षाः इति तस्मिन् काले बोनसाय वृक्षाः आसीत् इति तदा कुमारसम्भवे नास्ति मेघसन्देशे अपि कालिदासः उक्तवान् तत्र विषयं तत्र कालिदासः अपि वामनवृक्षविषये वक्तुम् अत्रापि वामनतनुवृक्षविद्या इति प्रकरणे तत्र अत्र सर्वापि अस्माभिः द्रष्टुं शक्यते न केवलं तत् वृक्षारोपणफलान्यपि वृक्षः कस्मिन् समये आरोपणं करणीयम् इत्यादि विशेषाः तत्र प्रस्ताविताः सन्ति एतत् सर्वं वृक्षविज्ञानं बाटनी इति भवति केवलं तत् ज़ुवालजि तस्य व्यवहारः शब्दस्तु ZOO इति भवति
उच्चारणं तु सुवालजित वक्तव्यम् इति मम मित्रम् उक्तवान् पूर्वं स्पेल्लिङ्ग् अस्ति सुवालजि नाम वदति किन्तु तस्य उच्चारणं कथं करणीयम् इति चेत् सुवालजि इति वक्तव्यम् इति सु कथम् आगतम् तदेव आङ्ग्लभाषायां पश्यति इति तत्रापि जन्तूनां विषयः विज्ञानमस्ति पालनं गवानाम् अनन्तरं गजानां पालनं तदनन्तरं केवलं न अश्वादीनां आरोहणम् इत्यादि विशेषाः तत्र अस्माभिः द्रष्टुं शक्यते जन्तुविज्ञाने अपि गव आयुर्वेदः तत्र आयुर्वेदम् अपि च गोमयम् इत्यादिकमस्ति किल गोपञ्चकेन अस्माकं शरीरे रोगाः नश्यति इति अस्माकं यस्मिन् गृहे गावः दुःखिताः भवन्ति सः नरकलोकं गच्छति इदानीं सर्वे बहवः जनाः गोहिंसां कुर्वन्ति ते सर्वे नरकाय साक्षात् रिजर्वेशन् तत्र स्थापितवन्तः कृते तत्रैव गच्छन्ति यद् गृहे दुःखिता गावः तयाति नरकं नरः गो विप्रपालनं कार्यं राज्ञा गो शान्तिमावदे गानं पवित्रा गवां पवित्रा माङ्गल्यां तत्र गो विषयः तत्र प्रस्तावितः अस्ति तदनन्तरं न केवलं तत् पञ्चगव्यप्राशनेन गोमूत्रं गोमयं गोक्षीरं गोदधि गोघृतं मिलित्वा पञ्चगव्यं भवति पञ्चगव्यप्राशनेन शरीरे विद्यमानः रोगाः सर्वे रोगाः नश्यन्ति पापानि गच्छन्ति गोघृतेन वाक्सिद्धिः भवति गोघृतेन वाक्सिद्ध तदेव वदामः किल घृतेन वर्धते बुद्धिः इति वाक्सिद्धिः तथा भवति वाक्शुद्धिः भवति लोहादीनां शुद्धीकरणार्थं पञ्चगव्य उपयोगं कुर्वन्ति जनाः गोमूत्र गोमयोः प्रभावः अधिकतया विराजते उन्मादस्य अस्माकं म्याट् इति व्यवहारः तस्य शान्तिः अपि गोमूत्रेण चलति कुष्ठरोगनाशः भवति इति अग्निपुराणे स्पष्टतया उक्तमासीत् कफरोगनाशनम् इत्यादिकं तदपि शिशूनां रोगाणां नाशनमपि अग्निपुराणे सूचितमस्ति चर्मरोगाणां नाशनमपि तस्य विवरणम् आयुर्वेदरूपेण चर्मरोगनाशनः अपि अग्निपुराणे तदनन्तरं तत्र दर्शितमस्ति अश्वादीनाम् आयुर्वेदः इति अश्वचारणपद्धतयः अश्वानां लक्षणानि एतानि सर्वाणि तत्र मत्स्यपुराणे अग्निपुराणे मत्स्यपुराणे गरुडपुराणे प्रत्येकतया विलिखितानि सन्ति न केवलं तत् अश्वशिक्षणपद्धतयः तत्र दर्शिताः प्रातःकाले वल्गमुद्धृत्य अश्वम् उत्पात्य पृथगत्या चारणं करणीयं सायं समये नालं विना धृत्वा मन्दं मन्दं चालनीयमिति तस्मिन् समये कथम् अश्वचारणं करणीयमिति अपि वदति अश्वशिक्षणपद्धतयः अश्वारोहकलक्षणानि कीदृशानि भवेत् इति तत्र स्पष्टतया विज्ञानशास्त्रे अस्माकं कृते अश्वानां व्याधयः तेषां निवारणोपायाः अपि भवति शिरः स्वेदः कथं भवति इति स्थूलरोगाः कथं नाशन्ति तदेव गजानां विषये अपि गजानां लक्षणानि मुक्तानि तत्रैव गजलक्षणं चतस्रः जातयः गजेषु तत्र भद्रा मन्द्रा मुर्गा संकीर्णा इति गजेषु भद्रा जातिः श्रेष्ठः भद्रा जातिगजः श्रेष्ठः मन्दा जातिः मध्यमः मुर्गा जातिगजः कनीयान् संकीर्णा जातितमः अधमः इति तत्र अस्माकं कृते पुराणेषु तत्सर्वं विष्णुधर्मोत्तरपुराणे विष्णुस्पष्टं जातितमस्ति तत्र अपि च गजानां व्याधीनां विषयेपि तत्र विज्ञानं तद्दर्शितं पाकलेषु च सर्वेषु कर्तव्यम् अनुवासनं घृततैलाभ्यां तैलाभ्यङ्गयुक्तानां स्नानं वातमिति स्नानादिकं कथं करणीयमिति न केवलं तत् सर्पादीनां विषये चिकित्सा भवति सर्पः दंशनं करोति चेत् तस्य चिकित्सा कथं भवति इति सर्पेषु श्रेष्ठः कदा के विज्ञानरूपेण शेषः वासुकिः तक्षकः कर्कोटकः पद्मः महापद्मः शङ्खपालकः नङ्गपालः कुलिकः इति अष्टौ नागाः तत्र प्रकीर्तिताः तत्रापि तत्र ब्राह्मण तत्रापि अष्टसु नागेषु प्रथमौ द्वौ ब्राह्मणजातीयौ ततः द्वौ क्षत्रियौ अनन्तरं वैश्यजातीयौ तदनन्तरं शूद्रजातीयौ इति तत्र व्यवहारः अस्ति विज्ञानम् अस्माकं सर्पाणां
घनसंख्या अपि तत्र दृश्यते केवलं तत् दष्टचिकित्सा अपि अस्ति विषं कथम् इति द्विविधमिति जङ्गमं स्थावरमिति द्विविधं विषयमस्ति तत्र आदौ सर्प मूषकादीनां विषं जङ्गमं पदं भवति शृङ्गादिविषं स्थावरं द्वितीयं भवति इति नमस्ते रुद्रमन्यमा इति मूलमन्त्रानुसारं नीलग्रीवं महेश्वरं पूजयित्वा कृष्णनाशं कर्तुं शक्यते इति स्पष्टं भवति एतत् सर्वं विज्ञानविषये एव तदनन्तरं बलाकाः नाम आन्ध्रभाषायां बेग्गुरुपक्षी व्यवहरामः तत्र आकाशे गच्छन्ति किल सायं समये पङ्कः गच्छन्ति वा बलाकानाम् इति गर्भाधानक्षणपरिचयात् नूनमाबद्धं क्षणपरिचयात् कालिदासेन मेघसन्देशे लिखितमस्ति गर्भाधानक्षणपरिचयात् नूनमाबद्धमाला सेविष्यन्ते नयन सुभगम् ये भवन्तं बलाकाः इति क्रमशः गच्छन्ति आकाशे तेषां गर्भसंधानं नाम आषाढमासे नाम वर्ष ऋतौ तेषां गर्भसमयः इति भवति बलाकानां गर्भधारणसमयः भवति नराणां विहाय एकं वयं वाक्यं वयं शृणुमः नरेण केवलं नराणां कृते मानवानां कृते तत्र नियमः नास्ति नियमरहितः मानवः अस्ति जन्तवः पशुपक्ष्यादयः सर्वे नियमसहिताः एव ते केवलं तेषां काले एव तेषां कार्यक्रमान् कुर्वन्ति मानवः अकालं वा सकालं वा यदा कदा वा कर्तुं शक्नोति नराणां विहाय सृष्ट्या सर्वेषां जन्तूनामपि गर्भधारणविषये सन्तानोत्पत्तिविषये नियमाः सन्ति किन्तु मानवानां तथा नास्ति नियमरहितः मानवः इति वक्तुं मेघाभिकामः परिसम्पतन्ति सामोदिता भाति बलाकपङ्क्तिः वातावधूता वरपुण्डरीकी लम्बेव माला रचितां वरस्याख्यं तत्र लिखितमस्ति रामायणे अस्ति तदा इति अस्माकं कृते तत्र स्पष्टतया दर्शितमस्ति तदनन्तरं शारीरिकविज्ञानमस्ति शारीरिकविज्ञानम् अनाटमी इति वयं व्यवहरामः तदर्थं स्नानं कथं करणीयम् इत्यादि विशेषाः अपि तत्र दर्शिताः सन्ति अपि च कुत्र किमर्थं स्नातव्यं वयं स्नानं कुर्मः विद्याकाङ्क्षिणा गृहे वा जलाशये वा स्नातव्यम् विजयार्थिना तीर्थे जले स्नातव्यम् पुत्रार्थिना समुद्रजले स्नातव्यम् सौभाग्यकामिना गृहे स्नातव्यम् गर्भस्रावात् दुःखिता नारी पुष्करिण्यां स्नानमाचरेत् मृतपुत्रकया नाम जननादेव जनन अनुपदमेव पुत्रः भवति चेत् अशोकवृक्षसमीपे स्नातव्यम् रजोदर्शनकाङ्क्षिण्या स्त्रिया पुष्पयुक्ताशये स्नातव्यम् ज्वरपीडा निवारणार्थं ग्रहबाधा विमुच्यार्थं च देवालये स्नानं करणीयं देवालयं गत्वा तत्र स्नानं करणीयम् इति तत्र अस्माकं कृते घृतस्नानम् आयुर्वर्धकरं भवति गोमयस्नानं लक्ष्मीप्रदं भवति गोमूत्रस्नानं पापनाशकं भवति क्षीरस्नानेन बलवृद्धिः भवति दधिस्नानं लक्ष्मीवर्धकं भवति कुसुमोदकस्नानं पापनाशकं भवति पञ्चगव्यस्नानं सर्वकाम्यप्रदं भवति शृङ्गोदकस्नानं पापविनाशकं भवति तत्र लिखितमस्ति एतत् सर्वम् अग्निपुराणे तैत्तिरीयोपनिषद्या तत्र दर्शितमस्ति अन्नं बहु कुर्वीत इति आहारविषये तत्र अस्माभिः दर्शितमस्ति तदेव अनन्तरं सात्विकाराः आहारः इत्यादि विशेषाः तत्र अस्माभिः अनन्तरं गर्भोत्पत्तिक्रमः अपि एषः अपि विज्ञानविशेष एव गर्भोत्पत्तिक्रमः कथं भवति इति तस्मिन् मासे किं भवति इति तत्र स्पष्टतया उक्तं प्रथमे मासे जीवः गर्भे विशति द्वितीयमासे घनीभूतं भवति तृतीयमासे अवयवाः आगच्छन्ति चतुर्थे मासे अस्थि मांसं त्वक् अभविष्यति पञ्चमे मासे रोमाः षष्ठमासे चैतन्यम् आगच्छति सप्तमे मासे दुःखानुभवं प्राप्नोति सप्तमे मासे मात्रा भुक्तम् आहारं स्वीकरोति पूर्वजन्मवृत्तान्तं स्मरति पृष्ठभागम् अभिमुखीकृत्वा भूत्वा निष्ठति अस्यां गर्भे वसामि इति जानाति अंधकारे अधिकपीडाम् अनुभवति अष्टमनवमासयोः उद्विग्नतां प्राप्नोति इत्यपि तत्र विषयः अस्माभिः लिङ्गधारणविषयः अस्माकं वक्तुं शक्यते स्त्रीणां गर्भं दृष्ट्वा एव उदरे विद्यमान शिशोः लिङ्गनिर्धारणम् अस्माकं पूर्वजाः निश्चयं कुर्वन्ति
एतत् सर्वम् अग्निपुराणे लिखितमस्ति। इदानीन्तनवा स्कानिङ्ग् कृत्वा तत् कृत्वा एतत् कृत्वा सर्वं कृत्वापि पुनः तेषां निश्चयं नास्ति। प्रथमं पुरुषः वदति, तदनन्तरं स्त्री वदति। गर्भवतीनाम् उदरमध्ये गर्भवतीनाम् उदरं मध्यभागे अस्ति चेत् शिशुः नपुंसकः भवति। उदरस्य वामभागे भवति चेत् शिशुः स्त्री भवति। उदरस्य दक्षिणभागे भवति चेत् पुरुषः भवति। यत् अस्माकं कृते तत्र स्पष्टतया लिखितमस्ति। मध्ये क्लीवस्तु वामे स्त्री, दक्षिणे पुरुषस्थितिः इति अग्निपुराणे लिखितमस्ति। अनन्तरं पञ्चभूतेभ्यः अवयवनिर्माणमपि तत्र अस्माभिः भूमैः घ्राणं केशनखं गौरवं स्थिरतो स्थितः मातृजानि मुदून्यत्र अङ्गानि हृदयानि च इति तत्र धर्माः अपि मातृधर्माः पुत्रधर्माः सात्विकगुणाः एते गुणाः सर्वे तत्र आगच्छन्ति। न केवलं तत् चर्माणि षडन्तराणि अपि च चर्मे विद्यमान षडन्तराणि अपि किम् अस्ति इत्युक्ते तत्सर्वं तत्रैव ज्ञातरूपेण भवति। गर्भशुद्धिः अपि शरीरे गर्भे शुद्धिः गर्भस्य शुद्धिः अपि अस्माकं कृते उक्तं। तत्सर्वं तत्र रामायणे दर्शितमस्ति। मेधावी ततो ज्ञात्वा स किञ्चित् इदमुत्तरं लब्धसम्यक् ततः वेदज्ञो नुपमब्रवीत् इष्टितेऽहं करिष्यामि इति पुत्रकामेष्टिं करोमि इति दृष्ट्वा तत्सर्वं कृतवान् इति। अपि च न केवलं तत् गर्भवतीनां नियमाः उक्तवन्तः। गर्भस्रावस्य चिकित्सा अपि उक्ता। गर्भवतीनाम् उपचारः अपि दर्शितः, तत्रैव दर्शितः। तदनन्तरं भावानुकूलगर्भधारणं मनसि यः भावः अस्ति तादृशभावरूपेण पुत्रः उत्पद्यते। एतदपि अस्माकं कृते विष्णुपुराणे लिखितमस्ति। न केवलं तत् शस्त्रचिकित्सया शिशूनाम् उन्नयनं केवलं इदानीं वयम् आपरेशन् कृत्वा सर्जरी कृत्वा पुत्रस्य बहिः शिशूनाम् उन्नयनं कुर्मः। तदा पूर्वकालमेव ते कृतवन्तः। अश्मकः इति तस्य सौदासनामकस्य इक्ष्वाकुवंशस्य राज्ञः पत्नी मदयन्ती शापवशात् सौदासः स्त्रीभोगम् अत्यजत्। सः पुत्रान् अकामयत्। तस्य प्रार्थनया वसिष्ठः राजपत्न्यां मदयन्त्यां गर्भाधानम् अकरोत्। मदयन्ती गर्भवती जाता। 7 वर्षानन्तरमपि तस्याः प्रसवं नागतं। सा दुःखेन अस्म्यखण्डेन पाषाणखण्डेन तत्र गर्भच्छेदनं कृत्वा शिशोः उन्नयनं कृतवती। केवलं कष्टतरं एतत् सर्वम् आश्चर्यचकितं भवेत्। तत् कार्यं पुराणकाले स्त्रियः एव कृतवन्तः। आपरेशन् सर्वं स्वयमेव कृतवन्तः दुःखं वसिष्ठस्य अपुत्रेण। अनन्तरं विच्छिन्नपिण्डात् शिशुजननं। पिण्डः विच्छिन्नः अभवत्, ततः शिशूनां जननं कारितम्। एतत् सर्वं विज्ञानविषयमेव। अपि च अन्यासां गर्भस्वीकरणम्। एका पत्नी नाम एकस्य महाराजस्य पत्नीद्वयम्। एका पत्नी जाता अभवत्। तदा द्वितीया पत्नी किं कृतवती, अत्र आगत्य एतस्याः गर्भं स्वयं स्वीकृतवती। तदा आगतवान् बलरामः। गर्भ आकर्षणात् जातः बलरामः सङ्कर्षणः इति। वसुदेवस्य पत्नीद्वयं, रोहिणी एका अस्ति, अत्र एका देवकी अस्ति। देवक्याः गर्भं स्वीकृत्य रोहिणी तत्र गतवती, तत्र बलरामं प्रसूता। अतः अन्यासां गर्भसङ्कर्षणास्तां वा आहुः सङ्कर्षणं भुवि रामेति लोकरमणात् बलभद्रं बलोच्छ्रयम् इति महाभागवतेऽपि लिखितमस्ति। एतत् सर्वं विज्ञानविषये एव। एतत् स्पष्टीकरोति। अपि च कुम्भेषु कुटपात्रेषु तत्र जननादिकं भवति। विचित्रजननान्यपि भवन्ति। तत्र भरद्वाजः एतस्य जननं विचित्रमभवत्। न केवलं तत् द्रुपदः, द्रोणाचार्यः, वरुणः, आञ्जनेयः, कुमारस्वामी, सत्यवती इत्यादिकं सर्वे अपि तत्र स्त्रीपुरुषाणां संयोगं नास्ति। स्त्रीणाम् उदरे एव नास्ति। तत्र पुत्रः वा कुमारस्वामी तत्र अभवत्। स्थिरजन्मा षडाननः इति तत्र एतदपि सैन्स् आधारणं। तत्र विवरणमस्ति अस्माकं समीपे विष्णुपुराणे, महाभारते, आदिपर्वे स्पष्टतमं विद्यते। न केवलं तत् लिङ्गपरिवर्तनमपि, सेक्स् चेञ्ज्। इदानीं वयं पुरुषः स्त्रीरूपे, स्त्रियः पुरुषरूपे गच्छन्ति। तदेव ब्रह्मवैवर्तपुराणे श्रूयते हि पुरा सौम्या कर्दमस्य प्रजापतेः पुत्रो वाह्नीश्वर श्रीमान् इळो नाम सुधार्मिकः। इळः नाम पुत्रः जञ्जातः। तत्र एकस्मिन् गमनात् तत्र उद्यानवनं गत्वा तत्र सः
स्त्रीरूपेण परिवर्तितः एतत् सर्वं पुनः पुत्ररूपेण पुरुषरूपेण तत् केवलं विज्ञानं सर्वं मत्स्यपुराणे अनन्तरं पद्मपुराणे च विष्णुधर्मोत्तरपुराणे च स्पष्टतया उक्तमस्ति न केवलं तत् पुरुषाणामपि सन्तानप्राप्तिः मान्धातृजननमस्ति मान्धाता पुरुषस्य एव जननं कृतवान् तस्य स्त्री मातुः गर्भे आगतवान् न पितुः गर्भे गर्भतः समागतः मान्धाता येन मां धत्स्ये मांधाता किं धास्यति कुमारोऽयं स्तन्ये रोषयते भुजं मांधाता वत्समारोधीः इति इन्द्रो देशिनीमदात् इन्द्रः आगत्य तस्य अंगुष्ठं शिशोः मुखे स्थापितवान् ततः क्षीरमागतं सः जीवति अतः मान्धाता तस्य नाम अतः तदेव इदानीमपि पुरुषस्य गर्भाशयमस्ति इति श्रीकाकुळे श्रीकाकुळं जिल्लापलानि तत्र 96 नाम 96तमे वर्षे मे मासे सप्तमदिनाङ्के पत्रिकाद्वारा प्रकटिता पुरुषेषु गर्भाशयः अस्ति इति निश्चितमिति इदानीमपि दिनद्वयात् पूर्वं दिनचतुष्टयात् पूर्वम् एका वार्ता आगता सा तादृशी एव तदेव न अङ्गसन्धानं शरीरे भिन्नानाम् अङ्गानां सन्धानं भवति जरासन्धः तदेव अङ्गसन्धानं जरासन्धः तद् अनन्तरं वीरभद्रस्य ताडनेन शिरच्छेदनम् अभवत् दक्षस्य तदनन्तरं तस्य अन्यस्य जन्तोः शिरः तत्र स्थापितवन्तः विनायकः गजस्य शरीरमेव गजस्य शिरः एव अतः एतत् सर्वम् अस्माकं महाभागवते स्पष्टतया लिखितमस्ति स्कान्दपुराणे च विनायकः तदेव अस्माकं आन्ध्रभाषा पत्रिकायामपि इकपै तरलुकूडा मार्चबडुनु इति रूपेण तत्र ज्ञाननेत्रम् इति तत्र पत्रिकायां वार्ता आगता न केवलं तत् मृतदेह संरक्षणं देहः मानवः मृतः तदनन्तरं तस्य रक्षणम् इदानीं वयं किं कुर्मः बाटल् बाक्सेस् इति तस्य नाम किम् अस्ति मार्चरी बाक्सेस् तत्र स्थापयामः तत् किमपि नास्ति तत्र घृतकुम्भेषु पूर्णेषु तैलद्रोण्यां सततं तैलद्रोणीं स्थापयित्वा तत्र शयनं कृतवान् तदा शरीरः किमपि भग्नं न अभवत् इति तत्र पद्मपुराणेपि अयमेव विषयः स्पष्टीकृते सृष्टिखण्डे विषयः आसीत् इति गच्छ सौम्य द्विश्रेष्ठ इति तत्र स्पष्टतया प्रतिपादितं तदेव न इत्यादीनि तत्र विशेषाः विज्ञानविशेषाः सन्ति अपि च साङ्केतिकविज्ञानरूपेणापि विज्ञानं तत्र भवति अयस्कान्तं महाभागवते प्रह्लादः वदति तस्य पित्रा यथा भ्राम्यत्ययो ब्रह्मन् स्वयमाकर्षसन्निधौ इति महाविष्णोः समीपे मम मनः तत्र आकर्षं भवति इति अत्रापि आकर्षः अयः इति आकर्षः नाम अयस्कान्तः अयः नाम ऐरन् इति तत्र यथा भ्राम्यत्ययो ब्रह्मन् स्वयम् आकर्षसन्निधौ तथा मे भिद्यते श्वेतः तत्कर्मण अदृशः इति तत्र लिखितमस्ति महाभागवते सप्तमस्कन्धे पञ्चमश्लोके लिखितमस्ति केवलं तत् क्रेन् इत्यादिकं तस्मिन् समये आसीत् उत्क्षेपणयन्त्राणि उपलं नाम रत्नं राय् नाम पाषाणस्य उत्क्षेपणं ब्राह्मणं रामायणे बहुत्र रामायणे तत्सर्वं दृश्यते तत्वत् रामायणे अस्तिमात्रान् महाकायाः पाषाणाग्रां च महापाषाणां च महाबलाः पर्वतां च समुत्पाट्य यन्त्रैः परिवर्तन्ति च यन्त्रद्वारा तदेव कृत्वाकाशं निराकाशं यन्त्रोक्षिप्ता इवोपलाः यन्त्र उक्षिप्ताः यन्त्रेण वाहनानि नाम उपलाः नाम पाषाणानि यन्त्रेण क्षिप्ताः तदा दूरे क्रेन् इत्यादिकमपि तादृशकाले आसीत् इति केवलं तत्सर्वं विज्ञानविशेषमेव विमानानां विमानविज्ञानमपि भरद्वाजस्य शास्त्रमस्ति तत्सर्वम् अस्माकं पुराणद्वारा एव स्वीकृतमस्ति महाभागवते स्वीकृतं तदपि रामायणद्वारा स्वीकृतं पूर्वकालेन विमानं पृथिवी अप्स् अंतरिक्षेषु खगवत् वेगत स्वयं समर्थो भवेद्गन्तुं स विमान इति स्मृतः भूम्यां पृथिवी अप् जले एव आकाशे एव समानवेगेन गच्छति
सः एव विमानः इति पूर्वकाले उक्तं तत्र तत्सर्वं तत्र वैमानिकशास्त्रमिति तत्र विमानेषु भेदाः पुष्पका अजमुखा भराजा स्वयंज्योति कौशिका भीष्मका शेषा वज्रांगा दैवता रुक्मा सुंदरा त्रिपुरा त्रिपुरा इत्यादि विमानानि तत्र अस्माभिः द्रष्टुं शक्यते पुराणेषु तत्र स्पष्टतया उल्लिखितानि विद्यन्ते एतत् सर्वं विज्ञानशास्त्रस्य विज्ञानशास्त्रस्य प्रमाणभूतमस्ति तत् सर्वम् अपि च न केवलं तत् रोबोट् अपि रोबोट् नाम ताम्बूलकरण्डवाहिन्याः द्वारपालकयन्त्रं तादृशसमयेषु आसीत् इति द्वारपालिका यन्त्रमपि आसीत् पुंसो दारुणम् ऊर्ध्वरूपं कृत्वा निकेतनद्वारि तत्करयोजितदण्डं निषदादि प्रविशतां वर्तमा इत्यपि भोजेन लिखितमस्ति तत्र समराङ्गणस्य प्रकारकादिनां केवलं तत्सर्वं पूर्वकाले एव एतत् विज्ञानविषयं सर्वम् अस्ति इति अस्माभिः ज्ञातुं शक्यते न केवलं तत् ललितकला एतदपि विज्ञानमेव ललितकला विज्ञानं सर्वमपि विज्ञानं विषयः रत्नादीनां परीक्षा न केवलं तत्र गानविषयः स्वरभेदाः एतत् सर्वमपि वैज्ञानिकविषयाः एव अस्माभिः वक्तुं शक्नुमः इति वक्तुं शक्नुमः न केवलं तत् ज्योतिषविज्ञानमस्ति ज्योतिषविज्ञानमपि विज्ञानविषयमेव तदनन्तरं ग्रहाणां दशाकालः सूर्यदशा वयं वदामः किल रवि सूर्य इत्यादिकं दशा इति सप्तवर्षाणि 17 वर्षाणि 9 वर्षाणि वयं वदामः एतत् सर्वं विवरणं पूर्वकाले अस्माकं समीपे एव विद्यते शिलासङ्ग्रहणं नाम शिल्पनिर्माणार्थं शिलानाम् आनयनमपि तदर्थं तस्मिन् काले आनयनं पर्वतानाम् अभावे तु गृह्णीयात् ऊगतां शिलां पाण्डुर आहार्यणाजीना कृष्णशातात् वर्णिनाम् इति तत्र भेदः तत्र शिलासङ्ग्रहणस्य शिलापूजनं कृत्वा आनेतव्यमिति प्रतिमानिर्माणं तत्र व्यवहारः तत्र चित्रनिर्माणविज्ञानमपि तत्र स्पष्टतया अस्माकं कृते विष्णुधर्मोत्तरपुराणे तृतीयभागे विशेषतया प्रोक्तः अस्ति न केवलं तत् लोक उपकारकाः विद्याः अपि तत्र सूचिताः सन्ति लोकोपकारका विद्याः नाम सर्वं अस्ति सर्वभूतऋतुक्रिया उल्लापनविद्या पादलेपनविद्या वयं जानीमः किल प्रवरः उपरि गतवान् हिमोत्पर्वतं गतवान् इति तत्र अवसानि पद्धतिद्वारा लिखित पुस्तके अपि तत्र तादृशं मनुचरित्र मध्ये तत्र स्वेच्छारूपं धरति बल अतिबल युवकरणविद्या जरास्वीकरणविद्या पद्मिनीविद्या नरसिंहविद्या वैष्णवीविद्या मोहिनीविद्या जलस्तम्भनविद्या महाभारते दुर्योधनः जलस्तम्भनं कृत्वा अतः तत्र गुह्यरूपेण स्थितवान् इति तदनन्तरम् एतत् सर्वम् एते विद्याः अपि विज्ञानविशेषम् इति वक्तुं शक्नुमः एते विद्याः सर्वे अपि अग्निपुराणे ब्रह्मवैवर्तपुराणे सर्वत्र स्पष्टरूपेण दर्शितानि न केवलं तत् इत्यादयः बहूनि विशेषाणि तत्र सन्ति समयाभावात् इतः वक्तुं न शक्नोमि क्षम्यतां स्वस्ति एतत् सर्वं मम गुरूणां कृपया मया उक्तं धन्यवादाः मह्यम् एतत् अवकाशं दत्तवद्भ्यः वेदसंस्कृतिसमिति इति कार्यकर्तृभ्यः नमांसि भूयांसि दत्वा विरमामि नमोऽस्तु जयतु संस्कृतं जयतु भारतम् हरि ओम् ಧನ್ಯವಾದ ಶತಸಹಸ್ರಾಣಿ ಮಹೋದಯ ಅತ್ಯುತ್ತಮ ಅತ್ಯಂತ ಉಪಯೋಗಕರ ಅತ್ಯಂತ जीवनार्थम् आवश्यक विषयानि भवान् घण्टाभ्यन्तरे सर्वं भवान् उक्तवान् एतत्तु जीर्णं करणार्थं तु बहु समयम् आवश्यकं महोदय पुराणेषु भवता लिखितं वा PhD पुस्तकं मम अस्तु उत्तमं महोदय पुराणेषु वैज्ञानिकविशेषाः अत्युत्तमं महोदय अत्युत्तम पुस्तकमस्ति महोदयः DA शर्मा महोदयः मम मार्गदर्शकाः अत्युत्तमं महोदय बहून् धन्यवादान् अहं समर्पयामि भवतः चरणस्पर्शं करोमि महोदय धन्यवादः धन्यवादः महोदय अत्र प्रश्नाः सन्ति चेत् जनाः प्रष्टुं शक्यन्ते
तथा नास्ति इदानीम् अवधानमस्ति तत्रापि जूम् मध्ये एकम् अवधानमस्ति तत्र चलति तत्र मया तत्र गन्तव्यमस्ति इदानीमेव अध्यक्ष तत्र विशेषातिथिरूपेण द्विगुणित अन्तर्भाषायाम् अवधानं कुर्वन्ति पञ्चवादनतः तत्र मया गन्तव्यम् इदानीं क्षम्यताम्। अस्तु अस्तु महोदय, धन्यवादः। प्रभाकर राव महोदय किमपि वक्तुम् इच्छति वा? आकेल प्रभाकर राव महोदय। अस्तु अस्तु, धन्यवाद समर्पणं करोमि। महोदय नमस्कारः। भवतः अत्यन्त उत्तमविषयं नीत्वा एकघण्टा उक्तवान्, परन्तु सार्धघण्टा अर्धघण्टा भवान् उक्तवान्, उत्तममस्ति इति वास्ते अहं लिखितवान् प्रथमचरणं। सो द्वितीयचरणं तृतीयचरणमपि भवान् कर्तुं शक्नोति। आह्वयामि पुनः एकवारं कतिवारं भवान् कर्तुं शक्नोति, आह्वानमस्ति। आगामि समये कदा भवान् वक्तुं शक्नोति इति वदन्तु, पुनः एकवारं पुनः मिलामः। अस्तु, धन्यवादः। अत्र कोऽपि वक्तुं शक्नोति वा? विशालक्ष्मी भगिनी कोऽपि? राजगोपालन् महोदय। राजगोपालन् महोदय, श्रीराम महोदय। राजगोपालन् महोदय आगच्छन्तु। राजगोपालन् महोदय वक्तुम् इच्छन्ति वा? अन्म्यूट् करोतु महोदय। अन्म्यूट् करोतु महोदय, अन्म्यूट् करोतु। राजगोपाल महोदय अन्म्यूट् करोतु कृपया। మనం చేయాలంటున్నాడు. who have to do? బాబు, డాక్టర్ బాబు, లలితాజీ అన్మ్యూట్ పర్మిషన్ దదాతు. नमो नमः आचार्य। मम नाम वासुदेवन राजगोपाल अय्यङ्गार। भवान् सम्यक् उक्तवान्। पुराणेषु विज्ञानविषये उत्तमवार्ता महोदय, उदाहरणेन सह। राजगोपालन् महोदय क्षम्यतां, महोदय तु गतं, महोदय नास्ति अत्र, अन्यत् समावेशमस्ति, अतः तस्मिन् विषये वयं चर्चां कर्तुं शक्नुमः। चिन्ता नास्ति। पुराणेषु विज्ञानविषयेषु उत्तमवार्ता अस्माकम् आचार्य अद्भुत उदाहरणे सह अस्माकं मन ऊर्जां दत्तवान् इति बहु धन्यवादः। विज्ञानविषये अधिकतमम् अथर्ववेदे चर्चा कृता। अथर्ववेदे अस्माकं पुराणानि अस्माकं वेदानां व्याख्यानानि इति न संशय। यथा द्वयोः पुरुषयोः चर्चा एकः जिज्ञासयति, अन्य च सरलतया सुलभतया शब्दैः वैदिकतत्त्वं व्याख्याति। वस्तुतः वयं सर्वे छात्राः भवेम, तथा च एकः ऋषिः व्याख्याति। मूलतः संस्कृतवेदस्य शिक्षणस्य अतिरिक्तं व्यावसायिक वैज्ञानिक टेक्नोक्राट् च इति नाम्ना अहम् अनुभवामि। विज्ञानं तान् विषयान् निवदन्ति ये पंच इन्द्रियाभि संवेदयितुं शक्यन्ते, ते च अधिकवस्तुनिष्ठा सन्ति। मम अभिप्राये विज्ञान पुराण कोऽपि भेदः नास्ति। विज्ञानविषये यदा वयं वार्तालापं कुर्मः तदा वेदस्य वाक्ये एव भविष्यति। तथा एक पुस्तकम् अस्ति, इदानीं स्मरामि नाम। पुस्तकस्य शीर्षकं कालस्य आरम्भात् इति। In English, I remember the term. The name of the book was, it was like, it was told in the book, from the beginning of time. From the beginning of time. This is the title of the book. Panchada Purana Vishayam Parikshate.
एते सूर्य चंद्र पृथ्वी भूमंडलम लोकाः देव पाठलोक पंचम गवर्णनानि पुराण विषये कॉलेज इन इंग्लिश संस्कृते किं वदामि कोलेज द मिक्सचर कोलेजं निर्माण गंगाया अवरोहस्य तथा कथा एतेषाम् आख्यानानां सह सम्बन्धः भवति ते केवलं विषमलेखः न सन्ति इति दर्शयति. Means what I feel that there are so many things which we can relate with respect to the modern science. So basically this book also gives the it examines the universe of the Puranas in 5 parts. That is what as our Acharya was telling, Rangaacharyulu. Sun, moon, earth, Bhumandala and Lokas, Devaloka and Pataloka and all those things. In my opinion also, what I feel that as a geoscientist, we talk about the formation of ocean, formation of the landmass and all those things. So when we talk about all those things, it is there already discussed in the creation of the universe. So the thing is that collision of the stars, how the moon has formed. So all these things have been discussed in our Veda Vedanga. But only thing, the terms, terminology is what we have understood now through the modern science is different than what it has been specified there. So wonderful talk, very nicely discussed. I feel that he can be invited once again to give a much more elaborate talk with respect to some specific subjects related to particular Veda or Purana. So that would have been very nice. With a humble request, I thank one and all for speaking. And this team is ours only, no problem. But it is a very interesting subject. So whenever we want to, जब भी हम विज्ञान को वेद के साथ, वेद को विज्ञान के साथ जब उनका मिलाप करना चाहते हैं, उसका संगमम के बारे में डिस्कस करना चाहते हैं, उसके बारे में वार्तालाप करना चाहते हैं, तब हमें लगता है कि क्या हम वैज्ञानिक है या वेद को जो जिन्होंने लिखा, जिस समूह ने लिखा, ऋषि समूह ने लिखा, वो लोग ऑलरेडी वैज्ञानिक, हम लोग तो उनके जस्ट छात्र है, हम लोग सीख रहे हैं. That is why in our science we say we discover a thing, and invention is not at all possible because already it is there. We only discover, research. Research means which was already there and we have lost it. So in the ages, कुछ दिनों में, कुछ centuries में हम लोगों ने कुछ चीज को खो दिया, उसको whatever we have lost, we are going to research it. And that process of researching is important. And all the time, as our Prabhakar Rao Garu all the time says, we have to integrate our wisdom, knowledge, experience, talent, and rejuvenate the thing what we have lost and get back the things, glory back. With these words, I just express my thanks to one and all. Namo Namah. Dhanyavada. Punarmila. Namo Namah. Namaskar. धन्यवादः महोदय. प्रभाकर राव महोदय अत्र पंतुल रवींद्र कुमार महोदय प्रार्थनां कृतवान्. आंग्लभाषायाम् अपि प्रश्नाः प्रष्टुं शक्नुमः वा इति. अस्तु. So I request one and all, I inform one and all that we have permission to raise our questions in English language or Telugu language also. There is no problem, because this is a very interesting subject for all of us to really discuss and think, and like Rajgopalan Mahodaya said, very important topic actually. And always Prabhakar Mahodaya thinks that our jnanam is lost somewhere. We have to bring it out, so we should use all the languages actually. Astu, dhanyavadah. Ratnam Mahodaya, Vadlamudi Ratnam Mahodaya. Unmute कृत्वा Ratnam Mahodaya. Unmute. Okay. Permission dadat. Okay. She is no. धन्यवाद महोदय.
first of all, Acharya Rangaacharyulu Mahodayah Purana Vishesheshu Vijnana Vishayah Bahu Uttamaha Vaktrutavan Uktavan Dhanyavadah. Mama Nama Dr. Challa Ratnam Asti. I'm also very much interested in this topic, and in my paper that I have given in the webinars of the Veda Samskruti Samiti, I had mentioned the different various scientific topics that were discussed in the earlier the rishis, all those historical, I mean, the ancient shastras. So now, after listening to Dr. Rangaacharyulu, I understand that we should read any Purana or Veda or anything, not only when we are discussing one subject, one scientific aspect, we should see all the Puranas with that aspect, whether it is mentioned or not. And that is how we can write a paper. That's what I have understood after listening to the wonderful research of Dr. Rangaacharyulu. And thank you, sir, for giving us such a good opportunity to listen to such well-versed research. And I would definitely like to participate in more such research paper of Dr. Rangaacharyulu. So kindly arrange for some more such type of lectures. The research-oriented work of anybody from our ancient books and this thing, that is a very good type of study. In fact, thank you very much, sir. Thank you, Prabhakar Raoji and Anand Kumarji, for giving me this opportunity. Dhanyavadah. అండ్ ఐ థింక్ ఆల్సో ఆయన చాలా మంచి పుస్తకం రాశారు. ఈ రోజే నాకు తెలిసింది ఆ పుస్తకం తెలుగులో ఉన్నా సరే ఐ థింక్ మనందరం కొనుక్కుని చదువుకుని దానిలో అన్వేషణ చేయాల్సిన అవసరం అయితే చాలా చాలా ఉంది. పేరు చెప్పండి. పేరు అదే చూస్తున్నాను నేను. ప్రాణేషు వైజ్ఞానిక విశేష. సంస్కృతం. ప్రాణేషు వైజ్ఞానిక విశేష. పురాణేషు వైజ్ఞానిక విశేషాః. If you see the lecture, whole lecture, the principles of various scientific things have been discussed and indicated to us. And in my knowledge of reading Ramayanam and other books, this scientific knowledge was more detailedly discussed also in certain places. But most of those books where the application part of these principles. See, for example, he is talking about the construction of a house of 12-storied house. A 12-storied house, how to be constructed? How a connection? For example, Ramayanam, it was told how the bridge has been constructed. It was told there. How the Valmiki has very detailedly has told how it has been done. So similarly, the books must be there for every scientific principle that he talked about now. There must be some books having a detailed explanation and detailed application technology that was being used in those days, and we are missing those manuscripts. And that is to be done. And we have to, our target is the missing books, bringing back that thing and again refurbishing all those things and making again a scientific
book for each application of the principle. So, for example, he mentioned about 10 to 12 vimanas. We don't have all those application knowledge how to make that vimana. We have totally one book or two books out of 16 or 18 volumes of that Vimana Shastra. And that book contains only certain principles of preparing certain dhatus, that certain parts of the Vimana. But the whole Vimana, if you want to make, that's not sufficient. So where are the other 17 volumes? That is the very thing we are in bad position. That's why we are thinking that that is all myth sometimes. It's only somebody's idea only, that's all. It's not idea. It has been practically used. That when once practically used means some procedure must have been written somewhere. Application procedure must have been written somewhere. And where it has been written? What have been those books? Where are they? That search has been done to be done internationally, not only in India. In India also, a lot of books are there hiding in somebody's houses. For the fear of grabbing those knowledge by somebody, they are not bringing out, because earlier people took it away and spoiled it. So the same thing is still, fear is there in the people's mind, and they are hiding the books in their houses. And they are not bringing out, because the atmosphere has not been congenial for a person to bring it out confidently outside. So that atmosphere has to be created in the country. And the people who are in various countries, they should strive to enter into the museums and libraries of various places in the world and bring back that technology, either by taking those books or by copying those books or by learning those books. This target is to be done by whole Bharatiyas. It's not just going to other countries and earning money and eating and sleeping. That's not the only thing. The targets are to be fixed. The people have to have a conceptual thinking, how to bring back our glory to the country. Okay. With this, anybody else, Visalashmi ji, or anybody else would like to speak on this subject, or Sriramji? Not only Prabhakar garu, just to add to that, if you remember one boy who gave a lecture in Sanskrit, working for NASA, yeah. He made an opening statement. You guys always claim that our Puranas, our books are having this science. But where is it? At least you invent one thing. Yes. When somebody after somebody invents a book, invents something, then you claim that it is in our books. But you invent something. That's what he said. That's so that further answer I'm telling you, no? Yes. This, in Vimana Shastra, the book we have now has got the application technology which our Prabhuji was telling, how to make a particular dhatu. He has made it with the technology available in that volume. So if all the 18 volumes are available, probably that is available. We are not just saying Vimanam is there. We are saying a part of the Vimanam is to be made like this. And he made it and shown it. So that means application technology is there. For every science what we are talking in our Puranas or Vedas or whatever subsequent Granthas, Darsanas, etc. We lost those books. We have to bring back those books where they are available. If they have been already burnt away and lost, we have to reinvent it. That's all. We have to rewrite. Somebody has to, some rishis have to again to born and write again. That's all. Ratnam Mahoday, vadatu. Actually, there's one book by name Amsubhodhani, written by, supposed to be written by Bharadwaj Maharshi. Now, in that book also, the way to make some metals and the dhatus, all the ingredients, everything is mentioned, and how to make them also is there.
So that is even in the Vimana Shastra, that is also written by Bharadwaj Maharshi. Even in that, some more materials are used. So the way to make them is that. So such type of that is only one volume that is available of that 12 chapters are there written by in the same name, but they are not available. So such type of books, if they are present in all our libraries, our Sanskrit libraries, our this thing, so that information, if it is given, then somebody can take up the research work and can do something. I have one chapter only. I don't have the others, so I'm not able to study or make a study about that book much. There's not much to be written from that book, one book. So I want the information about such libraries where they can be available and where we can ask for copies, Xerox copies or something like that. Lalita Yes. Mahadev, Lalita BK. Have I raised my hand? Sorry, Mahodaya. Astu, Astu, Dhanyavadah. Rajagopalan Mahodaya. Just now, our Prabhakar Garu also said, and one more Bhagini also said, recent, maybe some months back or a year back, I attended one of the Indian Knowledge System seminar conference where I was also part of the thing in IIT Kharagpur. One professor and a lady professor, I'm not exactly knowing, maybe Mukhopadhyay or Mukherjee, I don't remember. They have done a wonderful compilation as far as the metallurgical point of view is concerned, or with all the metals and where they are quoted, and they have shown some of the scriptures, old scriptures also. So they are having the excellent, good library there in IKS unit of the IIT Kharagpur. The dean or head of that one is either Mukherjee or Mukhopadhyay. I'm not remembering. One more lady is also there, very popular in Sanskrit. So they gave a presentation for almost 1 hour, wherein they showed so many scriptures, so many things as far as the metallurgical aspects of this concern, and with the proof also. So what I feel that scriptures are, as Prabhakar has said, that everybody agrees that many things have been lost. Actually, as a researcher in nuclear field, being that too on a material science, I was also looking for many Vedic scriptures in Tamil, and even I discussed with one of the Kashmiri persons with language on in their what you call their own language, Kashmiri language, Sharda Lipi also. There are some scriptures are available in Sharda Lipi. He was telling me one, Mr. But I'm not remembering this number. It should be there in one of my records. So he was also referring, he's also a scientific person. And I was working on especially for understanding about the breaking of the nuclei, or how the Brahmandam is breaking, and also when they are talked about this one in the Purusha Suktam or the creation of this one, then naturally that is the similarity we have to take for the breaking of the atom by the neutrons in our atomic energy. Also for that respect, in that respect I was trying to see in some of the Tamil literatures, because those days I was not knowing much Sanskrit. Okay, now also I don't know much, but at least I know the little bit. But those days I was not, so I was referring to the Tamil literature. I could find some of the informations which was written in good olden days Tamili. It is not Tamil, it is Tamili, which has come from the Prakriti. They have followed it. And the Tulkapia has also given the reference for that one. And maximum reference on this one was given by the Desikacharya, Vedanta Desika, because he was basically a scientific person, mathematical person. So the thing is that what I'm feeling is that it is available in the Tanjore library, and even Madras Presidency College also something are available. And Madras, good old days they call Madras, now it is called as Chennai. So they are also having the lot of collections of these scripts. But unfortunately,
though I am from the Tamil Nadu, I am feel very sorry that we ourselves are not able to pursue the things in Tamil Nadu. So you know very well what are the reasons and other things, but some of them are available now in Mysore, that Granthalaya also. But what I'm telling, these are the things that we taken not as a big project, one small project with a very confined to certain aspects. Then we have to go for as a search team and then search wherever we get, then assimilate all those things and sit with all the experts, think over that one, and then we can resolve and slowly we can develop. But now at least the initiation has come, the thought has been ignited. That itself is a great start. So well begun is half done. So I think that many things have been lost. That is what I feel. Either it has been mixed or assorted, or it may be thrown away by many of the persons. So in Mysore, one of my students, she was telling young engineering student, first year or second year, I think I corresponded with Prabhakar Rao also, a year and a half back. I don't know. I'm not remembering. She was telling that in their house, in the old house, there will be in Tamil we call perai. Perai means one small hole will be, one socket will be made. In that one, they'll keep the lamp and all like that. Good old days, they used to keep this manuscript, this palm leaves inside that one and seal it on the top. And like that, she is having more than something around, maybe around thousands of palm leaves. Then I talked to our KKS University, Madhusudan Pennaji and others also, even Markedi also, both of them are my friends, Central Samskruti University VC. So they said that we can venture and all the things, but finally, everything, we are all good planners, but we are all very poor executors. That is what I feel after my many experience in government sector. But as a private agency on individual initiative, if we can take the lead, then with some youngsters are required, who has to be more dynamic to move around, inquire, because 99% nobody will give the audience in the first instant. 10 times you have to approach them. That's what is happening, sir. That is what is So happening. I tell you, because I tried myself in Tanjore especially for this Vedic astrology, because you know the Nadi Shastra is very popular. All of you know it because I'm practicing that one, and even the Samudrika Lakshanam also I'm practicing for last 10 years. So, but when I approached them and went to some of the one family, and they said where it is there on the Paranai we saw in Tamil. Paranai means in the house, kitchen side or something, they will keep one small slab type, bamboo stick slab. On that one, they'll put through everything. So it may be there like that, but nobody was taking much interest, and I tell you, it requires a lot of effort. We have to lose our ego, we have to insults. Sometimes we may get dejected also. Sometimes 90% we may not be achieving what we want in one single trip. Many a times we have to pursue it. But if we can have a team of youngsters who are having similar ideas, then we can think of and integrate and start with one library. Slowly we can see, because we have to be object oriented. Otherwise, it is just like searching a needle in the haystack. Yeah, needle is there in the haystack, but it is very difficult to search it. So we have to clear about the target. Either Viman Shastra, okay, start with the NAL and discuss and try. So this is what my humble suggestion, because I failed many a times approaching some of the persons. Very few things I could get in Tamil, but that too just for reading, they said you cannot take it. And library, they refuse to take even snapshot also. So for that, they say that you have to get the permission from the higher up somebody, from the Ministry of Archaeology and all those things. Rajagopalan sir, These are all the things. we are running out of time, and Yes. there is one Mr. Vivek Garg is waiting. I will let him in. Mahodaya, Vivek Garg Mahodaya. Namaste, Mahodaya. I just want to say that Sri Ravi Shankar University and there is one girl which is posted over there. There's a Jharna, and they are working a lot on the manuscripts because they are situated in the Bhubaneswar. So they have the quite a regular approach to the universities of the south and the north both. So we have to take some help from the private universities because the mentor of these universities have direct access to the government also. So Sri Ravi Shankar, who has started a new university and have kept one department
called manuscripts. So they having, if we approach them, then they can have a direct approach to the Prime Minister and President. We can take the help from them also. And secondly, there are the many private museums also, or not the museums, but like the Maharaja Karna Singh. He having the nearly 150 manuscripts of the Gita, which was written, and the Tika, which was written at the time of 19th and the 17th century. So this kind of the writings can also be approachable. Regarding for the Tamil and the Kannada literature, I have not a much approach, but as far as the manuscripts, INGCA Indira Gandhi Institute of Cultural Arts is doing a lot of good job, and we can take the direct help from them. I'm learning right now on the Sharda and the Newari Okay. and Brahmi script. So Brahmis. you want some help from me, then we can share our ideas and do the common approach. Maybe one Mr. Bhatt is an expert on this Sharda Lipi. Vivek Gargi, you are in my contact list. Are you? Yeah, Vivek? I have learned from the Indica courses. Indica group. Garg Yeah. Sahab, are you in my contact list? Pardon? Are you in my contact list? Your Yeah, name is- sir, I'm in your contact list. Okay, thank you. I'm in a group also. Okay, thank you. So I'm please, also working on the temple architecture. okay, please produce some papers. What you have done? I will share with you. Yeah, please. You are in my another group, the Ved with Adhyatmam Pravah. Please give a message to me. Let us be in touch. Okay, sir. Definitely. We'll proceed together on this subject. Ratnam Mahoday. The I serve under the chairmanship of Dr. Professor Kuppa Venkatakrishnamoorthy Sastri. He has collected a lot of such manuscripts from all over India, and they have a lot of manuscripts. But now where they are, I don't know. They must have been handed over to Nagabani Sharma garu. Evaru? Kuppa Venkata Krishnamurthy garu handed over the whole ISR to Madugula Nagabani Sharma garu. Mahoday, Madugula Nagabani Sharma garu, you know, Sahasravadhani. Madugula Nagabani Sharma, I can approach Mahoday. Yeah, he is having a lot of all the ISR material. Yeah, Because then he has handed over to him, and our Murthy garu is there in our group. KVRS Murthy garu is there in our group. He is the director. He is already there with us. We can talk to him also. But, Even then Madugula Nagabani Sharma. you know, Madam Ratnam Mahoday, KVRS Murthy garu janati kalu. KVRS Murthy garu. He is the ISR director only. yes, Krishnamurthy. but library where it is, I don't know. Under control of Murthy garu and Nagabani Sharma garu. So they can provide us the list of books that are there, then we can do some reference book. Yeah, we'll talk to him. We'll talk. Thank you, sir. Yeah. బ్రహ్మశ్రీ మాడుగుల నాగపణి శర్మ గారు చాలా బాగా తెలుసు నాకు కూడా. నేను చాలా సార్లు వారి ఇంటికి కూడా వెళ్ళాను. ఆయన ద్విసహస్రావధానాలు 2 సార్లు చేస్తే రెండింట్లోనూ నేను అంటే పృచ్ఛకురాలిగా వర్క్ చేశా. ఒకసారి అడిగి ఆయన చూడండి. దగ్గరికి వెళ్ళేటప్పుడు కావాలంటే నేను కూడా రాగలను. మా వారు ఒకసారి వారితో మాట్లాడి చూడండి. మనం ఆ పుస్తకాలు చూడడానికి వీలవుతుందా, ఏం పుస్తకాలు ఉన్నాయి, ఏమిటి, మన లిస్ట్ ఉందా, ఏమున్నాయి పుస్తకాలు అక్కడ తెలుసుకోవడానికి వీలవుతుందా అని అడిగి చూడండి. అలాగే నేను అడుగుతా. మేము ఏమున్నాయి ఏమి తెలుసుకుందాం అనుకుంటున్నాము. అవైలబిలిటీ అవసరమైతే కాంటాక్ట్ చేయడానికి. ఆయన గనక తాళపత్ర గ్రంథాలు తన దగ్గర తీసుకుంటుంటే, యాక్చువల్లీ నా దగ్గర ఉంది ఇప్పుడు ఒక తాళపత్ర గ్రంథం. ఎప్పటిదో ఎంతమందినో కాంటాక్ట్ చేశాను, ఇది ఇవ్వనా మీకు అని. నాకు కాదమ్మా, మాకు కాదు అన్నారు. నా దగ్గరే ఉంది కానీ చిరిగిపోతుంది చాలా అంచులంతా. నా దగ్గర ఇప్పుడు ఉంది. దేని మీద తాళపత్ర గ్రంథం. ఏ సబ్జెక్ట్ మీద? అదేదో కూడా నాకు తెలియదు. మనం అంతా తెలుగులో ఉన్నట్టే ఉంటుంది కానీ అది చదవలేము. నాకు ఫుల్ చదవడానికి అయితే రాలా. మీకు చూపించమంటే మీ ఇంటికి వచ్చినప్పుడు తీసుకొచ్చి చూపిస్తా. చదవలేం మనకి అది. తెలుగులో ఉన్నట్టే ఉంటుంది కానీ. I learned that one reading the manuscriptology as a one complete paper in my MA Sanskrit.
So I feel that if she's having a Talapatra is there, Mr. Madhusudan Penna, you may be knowing who is the Yeah, I VC of know, the I know him, I KKC, know. you know him very well. He's also my Yeah. close friend. You can talk to him because they are having the Department of Manuscriptology. And if we can, if she can spare that one, or it can go, can donate it to even the KKSU, which they are doing on some research on the manuscriptology also. So I think that if we can talk to him, or if we want to talk to even our Central Sanskrit University Vice Chancellor, Professor Srinivas Varkedi, he is also my very close friend. He is also in regular contact. We can He's in ask him. Delhi. We can Varkedi is go a to- distance we president can of get Delhi. it read also. Delhi. We can utilize it if we can, instead of at one place. Professor Vishalakshi can through this one we can contact them, and Yes, if sir. can be given to them, the research scholars are there, and we can take the integrated effort from all the To persons. whomever you want me to give, I will give it, sir. I will hand it over. Sure, ma. Dr. Professor Madhusudan Penna, we can contact him. I will tell him on phone. In case Certainly. if it is there, he can contact. He's in Nagpur. He is in Nagpur. Nagpur. Now he is in Ramtay. Now he has come back to Nagpur only. He's our I group will of go madam. into He's one of Enapa? our advisor. He is there in our group, in our Vasalashwar is our boss group or something is there. Yeah, he's there. You can talk to him also. They are having a team, we can work on the manuscriptology. And Okay. even I have learned a little bit, but it has to be seen Please with send, different aspects. Good. please scan a page and send to Yeah, Rajagopal gar. yes, you can scan it. Yes. Scan a page and And send then to him. on different angle, miss one from with the light on one side, another light on the other side, so that what happens Okay. after depression and other things we can read it much better. Okay. Okay, I'll ma. send. You try Okay. it. In meantime, if we can do something, then we can Okay. see. Otherwise, we can ask our Madhusudan Pennaji and their group team. The department is there. Separate this one manuscriptology group is there. Okay. Okay, ma. Thanks, ma. Certainly. Thanks, ma. Thanks, ma. We can hand over to him and Vasalashwar gar. మనం తప్పకుండా పంపించచ్చు. ఇచ్చేస్తానండి. అది మేము ఏం చేస్తాం ఉంచుకుని, Hmm. నేను ప్రతి ఏడాది మా స్టూడెంట్స్ కి చూపిస్తూ ఉండేదాన్ని తాళపత్ర గ్రంథం అంటే ఇలా ఉంటుంది అని. ఇంకా రిటైర్ అయ్యాక దాన్ని కేర్ఫుల్ గా బీరువాలో పెట్టించా అలాగే ఉండేది ఓల్డ్ స్థితిలో. Okay, Okay, now ఇది Let డాక్టర్ us close. Let us close. ఏక నిమిషం. Yeah, డాక్టర్ PTG రంగాచార్యులు మహోదయాః విశిష్ట అతిథి పదవీ నిర్వహణార్థం అవధానాయ గతవంతః, పరంతు అస్మాకం కర్తవ్యమస్తి తేషాం మహోదయాయ కృతజ్ఞతా ప్రకటనం కర్తుం. అతః డాక్టర్ శ్రీ PTG రంగాచార్యులు మహోదయాః పురాణేషు వైజ్ఞానిక విషయాః విశేషాః ఇత్యంశం పురస్కృత్య అద్భుత ప్రసంగం కృతవంతః. వయం సర్వే కృతార్థాః జాతాః. ధన్యవాదాः మహోదయ. అహం మహోదయాయ వేద సంస్కృతి సమితి పక్షతః ధన్యవాదాన్ వితరామి. ప్రథమతః వేదానాం పరిచయం కృత్వా పురాణానాం ప్రాశస్త్యం మిత్రవత్ యథా హితమిచ్చంతి తత్ పురస్కృత్య వివరణం కృతవంతః. సమస్త శాస్త్ర విషయాः కేషు పురాణేషు ఉక్తవంతాः ఇతి అపి వివరణం కృతవంతः. అనేక వైజ్ఞానిక అంశాన్ని బహు పురాణేభ్యः స్వీకృత్య అత్యంత ఆసక్తికర అంశాన్ని వివరణం కృతవంతः. అతః వేద సంస్కృతి సమితి పక్షతः మమ పక్షతः మహోదయాయ కృతజ్ఞతాం వితరామి. కరతల సంస్కృతమితి ఏకం పుస్తకం ఆంధ్ర సంస్కృతం భాషా అధ్యయనాయ ఉపయోక్తుం గ్రంథమపి తేన లిఖితం తెలుగు భాషాయాం అనువాద సహితం. తత్ పుస్తకమపి బహు ఉపయుక్తం అస్తి. ఏ విద్యార్థినాం ప్రథమతః ప్రాథమిక level, first level as we say. So to learn for ordinary Sanskrit people, that book is very useful. So if any of our students of our group or Vedas 3 months Sanatan Dharman course also, if any of them want to learn Sanskrit, they can utilize that book also. If we ask him, he will hand it over to us. He will give the books to us because he is the writer and he is distributing, he said, in fact. So we can ask the books for him. I thank one and all. I thank our Veda Samskruti Samiti Adhyaksha Mahodayaya, Dr. Sri Akalla Hemakanta Prabhakara Mahodayam, and also Sri Akalla
अमरेन्द्र बाबू महोदयमपि कृतज्ञतां प्रकटयामि। स्वस्ति। धन्यवादः। नमस्कारः। अनन्तकुमार जी नमस्कारः महोदय समापनं कुर्मः। अत्युत्तमम् अत्युत्तमरूपेण भवती समीक्षां लिखितवती। धन्यवादः महोदय। ओम स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतम् सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः अस्तु। डॉक्टर बाबू महोदय आगच्छतु। जनगणमन कृपया गायन्तु। अस्तु। जनगणमन अधिनायक जय हे भारत भाग्य विधाता पंजाब सिंध गुजरात मराठा द्राविड उत्कल वंगा विंध्य हिमाचल यमुना गंगा उज्ज्वल जलधि तरंगा तव शुभ नामे जागे तव शुभाशिष मागे गाहे तव जय गाथा जनगण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे जय हिंद। जय हिंद। जय हिंद। जय श्री राम। जय श्री राम। जय जय श्री राम। श्री राम। नमस्कार। जय श्री राम। धन्यवादाः। समापनं कुर्मः।